क्या करने का? ये आवाज कर रहे हैं ना लोग इतना, लोगों को 1 मिनट दे दो आवाज। वो श्रीधर ले गया सुबह अपना साथ, और एक दर्शन। ओके, डाइन डन। इसमें कुछ कीर्तन और ऑन कर दो। क्या अच्छा नहीं लगता ना खाली? कौन सा ऑन करेगा? ठीक है।
Krishna, Hare Hare, Hare Rama, Hare Rama, Rama Rama, Hare Hare, Hare Krishna, Hare Krishna, Krishna Krishna, Hare Hare, Hare Rama, Hare Rama, Rama Rama, Hare Hare, Hare Krishna, Hare Krishna, Krishna Krishna, Hare Hare, Hare Rama, Hare Rama, Rama Rama, Hare Hare, Hare Krishna, Hare Krishna, Krishna Krishna, Hare Hare, Hare Rama, Hare Rama, Rama Rama, Hare Hare, Hare Krishna, Hare Krishna, Krishna Krishna, Hare Hare, Hare Rama, Hare Rama, Rama Rama, Hare Hare, Hare Krishna, Hare Krishna, Krishna Krishna, Hare Hare, Hare Rama, Hare Rama, Rama Rama, Hare Hare, Hare Krishna, Hare Krishna, Krishna Krishna, Hare Hare, Hare Rama, Hare Rama, Rama Rama, Hare Hare, Hare Krishna, Hare Krishna, Krishna Krishna, Hare Hare, Hare Rama, Hare Rama, Rama Rama, Hare Hare, Hare Krishna, Hare Krishna, Krishna Krishna, Hare Hare, Hare Rama, Hare Rama, Rama Rama, Hare Hare, Hare Krishna, Hare Krishna, Krishna Krishna, Hare Hare, Hare Rama, Hare Rama, Rama Rama, Hare Hare, Hare Krishna, Hare Krishna, Krishna Krishna, Hare Hare, Hare Rama, Hare Rama, Rama Rama, Hare Hare, Hare Krishna, Hare Krishna, Krishna Krishna, Hare Hare, Hare Rama, Hare Rama, Rama Rama, Hare Hare, Hare Krishna, Hare Krishna, Krishna Krishna, Hare Hare, Hare Rama, Hare Rama, Rama Rama, Hare Hare, Hare Krishna, Hare Krishna, Krishna Krishna, Hare Hare, Hare Rama,
Hare Krishna, dear devotees, Dandavat pranams to all the dear devotees. I welcome all of you on behalf of ISKCON Mangalore to this Shloka recitation program. So on this auspicious day of Ekadashi, we are going to recite the entire 700 shlokas. So it's very auspicious to recite 700 shlokas on this Ekadashi day with the association of devotees. I would request all the devotees, please stay muted and follow the reciter. At the end of each chapter, all of us will recite Hare Krishna Mahamantra together twice and continue to the next chapter. So now let us start the sloka recitation with the prayer. Hare Krishna. Om Namo Bhagavati Vasudevaya. Om Namo Bhagavati Vasudevaya. Om Namo Bhagavati Vasudevaya. Om Ajnanatimirandasya Jnananjanashalakaya Chakshurunmilitam Yena Tasmai Shri Gurave Namaha. Shri Chaitanya Manobhishtam Sthapitam Yena Bhutale Swayam Rupaha Kada Mahyam Dadati Swapadantikam Vandeham Shri Guruho Shri Yuta Padakamalam Shri Gurun Vaishnavamscha Shri Rupam Sagrajatam Sahagana Raghunathanvitam Tam Sajivam Sadvaitam Savadutam Parijana Sahitam Shri Krishna Chaitanya Devam Shri Radha Krishna Padan Sahagana Lalita Shri Vishakhanvitamscha Nama Om Vishnu Padaya Krishna Prestaya Bhutale Shrimate Bhakti Vedanta Swamin iti namine Namaste Saraswate Deve Gauravani Pracharine Nirvishesha Shunyavadi Paschatya Deshatarine Vancha Kalpatarubhyascha Kripa Sindhubhya Evacha Patitanam Pavanebhyo Vaishnavebhyo Namo Namaha Namo Mahavadanyaya Krishna Prema Pradayate Krishnaya Krishna Chaitanya Namni Gauratvishe Namaha He Krishna Karuna Sindhu Dinabandhu Jagatpate Gopesha Gopika Kanta Radha Kanta Namostute Tapta Kanchana Gaurangi Radhe Vrindavaneshwari Vrishabhanusute Devi Pranamami Hari Priye Jai Shri Krishna Chaitanya Prabhu Nityananda Shri Advaita Gadadhara Shri Vasadi Gaura Bhakta Vrinda Hare Krishna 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 Hare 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 Rama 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 Hare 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 Krishna. Hare Krishna. Shobha Mataji, can you please unmute and recite Gita Mahatmya? Do you have Gita Mahatmya, Mataji? I have Mataji, but can I share it? Yes. Yes, yes. I'm making a post, Mataji. Yes, Mataji. 1 minute. Is it visible, Mataji? Yes, yes, Mataji.
अथ गीता महात्म्या गीता शास्त्रम् इदं पुण्यं या पठेत् प्रयतात् पुमान् विष्णो पदम् अवाप्नोति भयाशोकादिवर्जिता. One who, with a regulated mind, recites with devotion this Bhagavad Gita scripture, which is the bestower of all virtue, will attain to a holy abode, such as Vaikuntha, the residence of Lord Vishnu, which is always free from mundane qualities based on fear and lamentation. Gītātyāyana-shīlasya pranayama parasya ca naiva santi papani purva janma kritani ca. If one reads Bhagavad Gita very sincerely and with all seriousness, then by the grace of the Lord, the reactions of his past mistakes will not act upon him. Maline mochanam pumsam jalasnanam dine dine sakre gitamrita snanam samsara malanashanam. One may cleanse himself daily by taking a bath in water, but if one takes a bath even once in the sacred Ganges water of Bhagavad Gita, for him the dirt of material life is altogether vanquished. Gita sugita kartavya kim manye shastravistare ya savyam padmanabhasya mukha padnabha vinisrita. Because Bhagavad Gita is spoken by the Supreme Personality of Godhead, one need not read any other Vedic literature. One need only attentively and regularly hear and read Bhagavad Gita. In the present age, people are so absorbed in mundane activities that it is not possible for them to read all the Vedic literatures. But this is not necessary. This one book, Bhagavad Gita, will suffice because it is the essence of all Vedic literatures, and especially because it is spoken by the Supreme Personality of Godhead. Bharatamrita sarvasnam Vishnu Gopala vinisrutam Gita sugita karta Gita gangodakam pitva punarjanma navidyate. By drinking Ganges waters of Gita, the divine quintessence of the Mahabharata, emanating from the holy lotus mouth of Lord Vishnu, one will never take rebirth in the material world again. In other words, by devotionally reciting the Gita, the cycle of birth and death is terminated. Sarvopanishadotgavo Dogda Gopala Nandana Pato Vatsa Sudhir Bhokta Dugdam Gitamrutam Mahat. All the Upanishads are like a cow, and the milker of the cow is Lord Shri Krishna, the son of Nanda. Arjuna is the calf, the beautiful nectar of Gita is the milk, and the fortunate devotees of fine theistic intellect are the drinkers and the enjoyers of that milk. Ekam Shastram Devaki Putra Gitam Eko Devo Devaki Putra Eva Eko Mantrasya Tasya Namani Yani Karmapi Ekam Tasya Devasya Seva. There need be only one holy scripture, the divine Gita sung by Lord Krishna. Only one worshipable Lord, Lord Shri Krishna, and only one mantra, his holy names. Hare Krishna, Krishna Krishna, Hare Hare, Hare Rama, Rama Rama, Hare Hare. And only one duty devotional service. Onto that supreme worshipable Lord
Shri Krishna. Hare Krishna. Hare Krishna, Mataji. Thank you. Hare Krishna. Can you please stop sharing the screen? Sure, sure. Yes. Yes, Supriya Mataji, you can start sharing the screen. Hare Krishna Mataji. Yes, Mataji. Yes. Yes, Priyadarshini Mataji, please unmute and start first chapter. Yes, Mataji. Hare Krishna. Hare Krishna. Om Namo Bhagavate Vasudevaya. Om Namo Bhagavate Vasudevaya. Om Namo Bhagavate Vasudevaya. Arjuna Vishada Yogo Namaha. Prathamodhyayah. Dhritarashtra Uvacha. Dharma Kshetre Kurukshetre. Samavetaayujutsavaha. Mamakah Pandavaschaiva. Kim akurvata Sanjaya. Sanjaya Vacha. Drishtva tu Pandavanikam. Yudham Duryodanastada. Acharyam upasangamya. Raja Vachanam abravit. Pashyetam Pandaputranam. Acharya Mahatim Chamum. Yudham Drupadaputrena. Tava Shishyena Dhimata. Atra Shura Maheshwasa. Bhimarjuna Samayudhi. Yuyudhano Viratascha. Drupadascha Maharathaha. Drushtaketushchekitanaha. Kashi Rajascha Viryavan. Purujit Kunti Bhojascha. Shaibhyascha Narapungavaha. Udhan Manyuscha Vikranta. Uttamojascha Viryavan. Saubhadro Dropadeyascha. Sarva eva Maharathaha. Asmakam tu Vishishtaye. Tani Bodha Tvidijotama. Nayaka Mama Sainyasya. Samnyartham Tan Pramimite. Bhavan Bhishmascha Karnascha. Krupascha Samitinjayaha. Ashwathama Vikarnascha. Saumadattisthathaivacha. Anye cha Bahava Shura. Madarthe Tyakta Jivitaha. Nana Shastra Praharnaha. Sarve Yuddha Visharadaha. Aparyaptam Tadasmakam. Balam Bhishma Bhirakshitam. Paryaptam Tvidame Tesham. Balam Bhima Bhirakshitam. Ayaneshu cha Sarveshu. Yatha Bhagam Avastitaha. Bhishmam eva Virakshantu. Bhavanta Sarva eva hi. Tasya Santanayan Harsham. Kuru Vruddha Pitamaha. Simhanadam Vinatyochaihi. Shankham Dadmau Pratapavan. Tata Shankascha Bheryascha. Panavanaka Gomukhaha. Sahasaivabhya Hanyanta. Sashabdastumulo Bhavat. Tata Shvetai Hageryukte. Mahati Syandane Sthitau. Madava Pandava Chaiva. Divyau Shankau Pradadmataha. Panchajanyam Rushikesho. Devadattam Dhananjayaha. Paundram Dadmau Mahashankham. Bhimakarma Frikodaraha. Ananta Vijayam Raja. Kunti Putro Yudhishthiraha. Nakula Sahadevascha. Sughosha Manipushpakau. Kashyascha cha Parameshwasaha. Shikhandi cha Maharathaha. Drishtadyumno Viratascha. Satyakischa Parajitaha. Drupado Draupadeyascha. Sarvashaha Prithivipate. Saubhadrascha Mahabahuhu. Shankhan Dadmuhu Prathak Prathak. Saghosho Dhartarashtranam. Hridayani Vyadarayat. Napascha Prithivim Chaiva. Tumulo Abhyanu Nadayan. Atha Vyavasthitan Drishtva. Dhartarashtan Kapidhvajaha. Pravritte Shastra Sampate. Dhanur Udyamya Pandavaha. Rushikesham Tada Vakyam. Idam iha ahi mahipate. Arjuna Vacha. Senayor Ubhayor Madhye. Ratham Stapaya Mechyuta.
यावद् एतं निरीक्षेऽहं कामान् अवस्थितान् कैर्मया सह योद्धव्यम् अस्मिन् रणसमुद्यमे योत्स्यमानान् अवीक्षेऽहं य एतेऽत्र समागताः धातराष्ट्रस्य दुर्बुद्धेः युद्धे प्रियचिकीर्षवः। संजय उवाच एवमुक्तो ऋषिकेशो गुडाकेशेन भारत सेनयोरुभयोर्मध्ये स्थापयित्वा रथोत्तमम् भीष्मद्रोण प्रमुखतः सर्वेषां च महीक्षिताम् उवाच पार्थ पश्यैतान् समवेतान् कुरूनिति तत्रा पश्चार्सितान् पार्थः पितॄन् अथ पितामहान् आचार्यान् मातुलान् भ्रात्रान् पुत्रान् पौत्रान् सखीं तथा स्वशुरां सुहृदश्चैव सेनयोरुभयोरपि तान् समीक्ष्य च कौन्तेयः सर्वान् बन्धून् अवस्थितान् कृपया परयाविस्तो विषीदन् इदम् अब्रवीत्। अर्जुन उवाच दृष्ट्वेमं स्वजनं कृष्ण युयुत्सं समुपस्थितं सीदन्ति मम गात्राणि मुखं च परिशुष्यति वेपतुश्च शरीरे मे रोमहर्षश्च जायते गाण्डीवं संसते हस्तात् त्वक्चैव परिदह्यते न च शक्नोमि अवस्थातुं भ्रमतीव च मे मनः निमित्तानि च पश्यामि विपरीतानि केशव न च श्रेयो अनुपश्यामि हत्वा स्वजनम् आहवे न काङ्क्षे विजयं कृत्स्न न च राज्यं सुखानि च किं नो राज्येन गोविन्द किं भोगैर्जीवितेन वा येषाम् अर्थे काङ्क्षितं नो राज्यं भोगाः सुखानि च ताइमे अवस्थिता युद्धे प्रणाम स त्यक्त्वा धनानि च आचार्या पितरः पुत्रा सतैव च पितामहाः मातुलाः स्वशुराः पौत्राः श्यालाः सम्मतिनस्तथा एतान् हन्तुमिच्छामि घ्नतो अपि मधुसूदना अपि त्रैलोक्यराज्यस्य हेतो किं नु मही कृते निहत्य धातराष्ट्रान्नः न का प्रीति स्यात् जनार्दना पापम् एवाश्रयेत् अस्मान् हत्वैतान् आततायिनः तस्मान्नार्हा वयं हन्तुं धातराष्ट्रान् सबन्धवान् स्वजनं हि कथं हत्वा सुखिनः स्याम माधव यदि अप्येतेन पश्यन्ति लोभोपहत चेतसः कुलक्षय कृतं दोषं मित्रद्रोहे च पातकम् कथं च न ज्ञेयम् अस्माभिः पापादस्मानिवर्तितुम् कुलक्षय कृतं दोषं प्रापश्चाद्भिर्जनार्दना कुलक्षये प्रणश्यन्ति कुलधर्माः सनातनः धर्मे नष्टे कुलं कृत्स्नम् अधर्मो अभिभवात्युते अधर्माद्भिभवात् कृत्स्न प्रदुषन्ति कुलस्त्रियः स्त्रीषु दुष्टासु वार्ष्णेय जयते वर्णसङ्करः शङ्करो नरकायैव कुलज्ञानं कुलस्य च पतन्ति पितरो येषां लुप्तपिण्डोदकस्त्रियाः दोषैरेतैः कुलज्ञानां वर्णसङ्करकारकैः उत्साद्यन्ते जातिधर्माः कुलधर्माश्च शाश्वतः उत्सन्नकुलधर्माणां मनुष्याणां जनार्दना नरके नियतं वासो भवत्यतनुशश्रमा अहो बत महत् पापं कर्तुं व्यवसिता वयं यद्राज्यसुखलोभेन हन्तुं स्वजनम् उद्यतः यादिमाम् अप्रतीकारम् अशस्त्रं शस्त्रपाणयः धार्तराष्ट्रारणे हन्युः स्तन्मे क्षेमतरं भवेत्
संजय उवाच एवमुक्त्वा संख्ये रतोपस्थ उपाविशत् विसृज्य स शरं चापं शोकसंविघ्नमानसः इति महाभारते इति श्री महाभारते शतसहस्रां संहितायां वैयासिक्यां भीष्मपर्वणि श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुन संवादे अर्जुन विशारद योगो नाम प्रथमोऽध्यायः। हरे कृष्णा कृष्ण कृष्ण हरे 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 राम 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 हरे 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 कृष्णा कृष्ण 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 हरे हरे राम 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 हरे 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 कृष्ण हरे कृष्ण हरे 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 राम हरे राम हरे राम राम Malama, please unmute Madi. Hare Krishna, I would request all the reciters, please add chapter number to your name, or you can rename with the chapter number so that it would be easy for me to locate you. Otherwise, you can raise your hand. And requesting all the reciters, no need to say Om Namo Bhagavate Vasudevaya again because we already prayed at the beginning, right? You can just start with the chapter. Yes, Kamalamma avare unmute ಮಾಡಿ. ಹರೇ ಕೃಷ್ಣ ಮಾತಾಜಿ. ಹರೇ ಕೃಷ್ಣ ಮಾತಾ ಸ್ಟಾರ್ಟ್ ಮಾಡಿ ಮಾತಾಜಿ. ತಥಾ ದ್ವಿತೀಯೋಧ್ಯಾಯಃ ಸಾಂಖ್ಯಯೋಗಃ ಸಂಜಯ ಉವಾಚ ತಂ ತಥಾ ಕೃಪಯಾವಿಷ್ಟಂ ಅಶ್ರುಪೂರ್ಣಾಕುಲೇಕ್ಷಣಂ ವಿಷಿದಂತಮಿದಂ ವಾಕ್ಯಂ ಉವಾಚ ಮಧುಸೂದನಃ ಶ್ರೀಭಗವಾನುವಾಚ ಕುತಸ್ತ್ವಾಕಶ್ಮಲಮಿದಂ ವಿಷಮೇ ಸಮುಪಸ್ಥಿತಂ ಅನಾರ್ಯದುಷ್ಟಮಸರ್ಗ್ಯಂ ಅಕೀರ್ತಿಕರಮರ್ಜುನ ಕ್ಲೈಂಬಂ ಮಾಸ್ಮಗಮಂ ಪಾರ್ಥ ನಮಹೇತತ್ವೈ ಉಪಪದ್ಯತೆ ಕ್ಷುದ್ರಂ ಹೃದಯ ದೌರ್ಬಲ್ಯಂ ತ್ಯಕ್ತೋತ್ತಿಷ್ಠ ಪರಂತಪ. ಅರ್ಜುನ ಉವಾಚ ಕಥಂ ಭೀಷ್ಮಮಹಂ ಸಂಖ್ಯೆ ದ್ರೋಣಂ ಚ ಮಧುಸೂದನ ಇಷುಭೇ ಪ್ರತಿಯೋತ್ಸಾಮಿ ಪೂಜಾಹರವರಿಸೂದನ ಗುರುನ ನತ್ವಾ ಹಿ ಮಹಾನುಭಾವಾನ್ ಶ್ರೇಯೋ ಭೋಕ್ತಂ ಭೈಕ್ಷಮಪಿ ಯಲೋಕೆ ಅತ್ವಾರ್ಥ ಕಾಮಾಸ್ತು ಗುರುನಿವಹೈವ ಭುಂಜಿಯ ಭೋಗ ರುಧಿರ ಪ್ರತಿಗ್ಧಾಂ ನಾಚೇತ್ ಚೈತತ್ ವಿದ್ಮಃ ಕತರನ್ನ ಗರೀಯಃ ಯದ್ವಾ ಜಯೇಮ ಯದೀವ ನೋ ಜಯೇಯುಃ ಯಾನೇವ ಹತ್ವಾ ನ ಜಿಜೀವಿಷಾಮಃ ತೇ ಅವಸ್ಥಿತ ಪ್ರಮುಖೇ ದಾಸ್ತರಾಷ್ಟ್ರಃ ಕಾರ್ಪಣ್ಯಂ ದೋಷೋ ಮಹತಾ ಸ್ವಭಾವಃ ಪೃಚ್ಛಾಮಿ ತ್ವಂ ಧರ್ಮ ಸಮೂಢಚೇತಃ ಯಚ್ಛ್ರೇಯಃ ಸಾ ನಿಶ್ಚಿತ್ತಂ ಬ್ರೂಹಿ ತನ್ಮೇ ಶಿಷ್ಯಸ್ತೇಹಂ ಶಾಧಿ ಮಾಂ ತ್ವಾಂ ಪ್ರಪನ್ನಂ ನಹಿ ಪ್ರಪಶ್ಯಾಮಿ ಮಮಾಪನುದ್ಯಾತ್ ಯಚ್ಚೋಕಮುಚ್ಚ ಕ್ಷಣಮಿಂದ್ರಿಯಾಣಾಂ ಆವಾಪ್ಯ ಭೂಮಾ ವಸ ಪದ್ಮರುದ್ಧಂ ರಾಜ್ಯಂ ಸುರಾಣಪಿ ಚಾಧಿಪತ್ಯಂ. ಸಂಜಯ ಉವಾಚ ಏವಾ ಮುಕ್ತ ಋಷಿಕೇಶಂ ಗುಣಾಕೇಶಂ ಪರಂ ತಪಃ ನಾಯೋತ್ಸ ಇತಿ ಗೋವಿಂದಂ ಮುಕ್ತಾ ತೂಷ್ಣೀಂ ಬಭೂವಃ ತಮುವಾಚ ಋಷಿಕೇಶಃ ಪ್ರಹಸನ್ನೀವ ಭಾರತ ಸೇನೆರುಭಯೋರ್ಮಧ್ಯೆ ವಿಷಿದಂತಮಿದಂ ವಚಃ. ಶ್ರೀಭಗವಾನುವಾಚ ಅಶೋಚಾನ್ಯನ್ವಶೋಚಸ್ತ್ವಂ ಪ್ರಜ್ಞವಾದಂ ಚ ಭಾಷಸೆ ಗತಸೂನಾಗತಾಂ ಶುಂಶ್ಚ ನಾನುಶೋಚಂತಿ ಪಂಡಿತಃ ನ ತ್ವೇವಾಹಂ ಜಾತು ನಾಸಂ ನ ತ್ವಂ ನೇಮೆ ಜನಾಧಿಪಃ ನ ಚೈವ ನ ಭವಿಷ್ಯಾಮಃ ಸರ್ವೇ ವಯಮತಃ ಪರಂ ದೇಹಿ ನೋಸ್ಮಿನ್ ಯಥಾ ದೇಹೇ ಕೌಮಾರಂ ಯೌವನಂ ಜರಾ ತಥಾ ದೇಹಾಂತರ ಪ್ರಾಪ್ತಿಃ ಧೀರಸ್ತತ್ರ ನ ಮುಹ್ಯತಿ ಮಾತ್ರ ಸ್ಪರ್ಶಾಸ್ತು ಕೌಂತೇಯ ಶೀತೋಷ್ಣ ಸುಖ ದುಃಖದ ಆಗಮಾಪಾಯಿನೋ ನಿತ್ಯ ತಾಂ ತಿತಿಕ್ಷಸ್ವ ಭಾರತ. ಯಂ ಹೀನಾ ವ್ಯತಯಂತೇತೆ ಪುರುಷಂ ಪುರುಷರ್ಷಭ ಸಮ ದುಃಖ ಸುಖಂ ಧೀರಂ ಸ್ವಮೃತತ್ವಾಯ ಕಲ್ಪತೆ ನ ಸತ ವಿದ್ಯತೆ ಭಾವಃ ನ ಭಾವೋ ವಿದ್ಯತೆ ಸತಃ ಉಭಯೋರಪಿ ದೃಷ್ಟೋಂತಃ ತನಯೋಸ್ತತ್ವದರ್ಶಿಭಿಃ ಅವಿನಾಶಿ ತು ತದ್ವಿದ್ಧಿ ಯೇನ ಸರ್ವಮಿದಂ ತತಂ ವಿನಾಶಮವ್ಯಯಃ ಸಾಸ್ಯ
न कश्चित् कर्तुमर्हति अन्तवन्ता इमे देहा नित्यसोक्ता शरीरिणः अनाशीनो अप्रमेयस्य तस्माद्युद्धस्य भारत या येनं वेत्ति अन्तारं यश्चैनं मन्यते अतम् उभौ तौ न विजानीतः नायम् अन्ति न हन्यते न जायते म्रियते वा कदाचित् नायं भूत्वा भविता वा न भूयः अजो नित्या शाश्वतोऽयं पुराणः न हन्यते हन्यमाने शरीरे वेदा विनाशिनं नित्यं य येनजमव्ययम् कथं सा पुरुषं पार्थ कं घातयति अन्तिकम् वांशांसि जीर्णानि यथा विहाय नवानि गृह्णानि नरोपराणि तथा शरीराणि विहाय जीर्णानि अन्यानि संयाति नवानि देहि नैनं छिन्दन्ति शस्त्राणि नैनं दहति पावकः न चैनं क्लेदयत्यापः न शोचयति मारुतः अच्छेद्योऽयमः अदाह्याम् अच्छेद्यो अय अदायो अयम् अक्लेद्यो शोष एव च नित्य सर्वगतस्थाणुः अचालोऽयं सनातनः अव्यक्तोऽयमचिन्त्योऽयम् अविकार्यो ह्यमुच्यते तस्मादेवं विदित्वैनं नानुशोचितुमर्हसि अथ चैनं नित्यजातं नित्यं वा मन्यसे मृतं तथापि त्वं महाबाहो नैवं शोचितुमर्हसि जात्यस्य ध्रुवो मृत्युः ध्रुवं जन्म मृत्यस्य च तस्मात् परिहारार्थे न त्वं शोचितुमर्हसि अव्यक्तादीनि भूतानि व्यक्तमध्यानि भारत अव्यक्तानि जनान्येव तत्र का परिदेवना आश्चर्यवत् पश्यति कश्चिदेनम् आश्चर्यवद्वतति तत्त्वैव चान्यः आश्चर्यवचैनन्न मन्यः शृणोति श्रुत्वाप्येनं वेदना चैव कश्चित् देहि नित्यमद्योऽयम् देहे सर्वस्य भारत तस्मात् सर्वाणि भूतानि न त्वं शोचितुमर्हसि स्वधर्ममपि चावेक्ष्य न विकम्पितुमर्हसि धर्मादियुद्धत्रयो अन्यत् क्षत्रियस्य न विद्यते यदृच्छया चोपपन्नं स्वर्गद्वारमपावृतं सुखिनः क्षत्रिय पार्थ लभन्ते युद्धमीदृशम् अत चेत् त्वमिमं धर्मं संग्रामं नः करिष्यसि तथा स्वधर्मं कीर्तिं च हित्वा पापमवाप्स्यसि अकीर्तिं चापि भूतानि कथयिष्यन्ति ते अव्ययाम् संभावितस्य च कीर्ति मरणादतिरिच्यति वयद्रणात् उपतरम् मत्स्यन्ते त्वं महारथः येषां च त्वं बहुमतः भूत्वा याशसि लाघवम् अव्याचवादं च बहुन् वदिष्यन्ति तव इतः निन्दन्तस्तव सामर्थ्यं ततो दुःखतरं नु किम् अतो वा प्राप्स्यसि स्वर्गं जित्वा वा भोक्ष्यसे महीम् तस्मादुत्तिष्ठ कौन्तेय युद्धया कृतनिश्चयः सुखदुःखे समे कृत्वा लाभालाभौ जयौ ततो युद्धया युज्यस्व नैवं पापं वाप्स्यसि एषा ते अभिहिता सांख्ये बुद्धिर्योगे तिमां शृणु बुद्ध्या युक्तो यया पार्थ कर्मबन्धं प्रहास्यसि नेहाभिक्रमनाशोऽस्ति प्रत्यवायु न विद्यते स्वल्पमप्यस्य धर्मस्य त्रायते महतो भया व्यवसायात्मिका बुद्धि एकेह कुरु नन्दन बहुशाखयनन्तश्च बुद्धय व्यवसायिनां यामिमां पुष्टितां वाचं प्रवदन्त्य विपश्चितः वेदवादरतः पार्थ नान्यदस्तीति वादिनः कामात्मनः स्वर्गपरः धर्मकर्म फलप्रदां क्रिया विशेष बहुलां भोगैश्वर्य गतिं प्रति भोगैश्वर्य प्रसक्तानां तया परुत चेतसां व्यवसायात्मिका बुद्धिः समदौ न विधीयते त्रैगुण्या विषया वेदः निष्प्रगुण्यपव अर्जुन निर्द्वन्द्वो नित्यसत्त्वस्थः निर्योगक्षेमः आत्मवान् यावन्हार्थ उदापाने सर्वतः सम्प्लुतोदके तावन् सर्वेषु वेदेषु ब्राह्मणस्य विजानतः कर्मण्येवाधिकारस्ते मा फलेषु कदाचन या कर्मफल हेतुर्भु मा हेतुसङ्गोस्तव कर्मणि
योगस्थ कुरु कर्माणि संगम त्यक्त धनुंजय सिद्ध सिद्धो सम भूत्वा समत्वं योग उच्यते दूरेण व्यहरं कर्म बुद्धियोग धनुंजय बुद्धो शरणमन्विच्छ कृपाण फलहेतवः बुद्धियुक्तो जहातिह उभे सुकृत दुष्कृते तस्माद् योगायुजस्व योगः कर्मसु कौशलम् कर्मजं बुद्धियुक्ता हि फलं त्यक्त मनीषिणः जन्म बन्ध विनिर्मुक्तः पदं गच्छन्त नामयम् यदा हे मोह कलिलं बुद्धिर्वति तरिष्यति तदा गतांसि निर्वेदं श्रोतवस्य श्रुतस्य च श्रुति विप्रतिपन्नाते यदा स्थास्यति निश्चला समाधावचला बुद्धिः तदा योगमवाप्स्यसि अर्जुन उवाच स्थितप्रज्ञस्य का भाषा समाधिस्तस्य केशव स्थितधिः किं प्रभाषेत् किमसीत प्रजेत किम् श्रीभगवानुवाच प्रजाहाति यदा कामान् सर्वान् पार्थमनोगतान् आत्मनेवात्मना तुष्टः स्थितप्रज्ञस्ततोच्यते दुःखेष्वनुद्विग्नः सुखेषु विगतस्पृहः वीतरागभयक्रोधः स्थितधीर्मनिरुच्यते यः सर्वार्थनभिस्नेहः तत्तत्प्राप्य शुभाशुभं नाभिनन्दन्ति न द्वेष्टि तस्य प्रज्ञा प्रतिष्ठिता यदा संहरते चायं कूर्मोऽङ्गानीव सर्वशः इन्द्रियाणेन्द्रियार्थभ्यः तस्य प्रज्ञा प्रतिष्ठिता विषयानि विनिवर्तन्ते निराहारस्य देहिनः रसवर्जं रसोपस्य परं दृष्ट्वा निवर्तते यततोऽपि कौन्तेय पुरुषस्य विपश्चितः इन्द्रियाणि प्रमातीनि हरन्ति प्रसभं मनः तानि सर्वाणि संयम्य युक्त आसीत मत्परः वशे हि यस्येन्द्रियाणि तस्य प्रज्ञा प्रतिष्ठिता ध्यायते विषयं पुंसः संगस्तेषुपजायते संगः संजयते कामः कामात् क्रोध अभिजायते क्रोधात् भवति सम्मोहः सम्मोहः स्मृतिविभ्रमा स्मृतिभ्रंशः बुद्धिनाशः स्मृतिभ्रंशः बुद्धिनाशः बुद्धिनाशात् प्रणश्यति रागद्वेषयुक्तैस्तु विषयेन्द्रियश्चरन् आत्मवश्यविधेयात्मा प्रसादमधिगच्छति प्रसादे सर्वदुःखानां हानिरस्योपजायते प्रसन्नचेतसो याशु बुद्धिपर्यवतिष्ठते नास्ति बुद्धिर्युक्तस्य नाचायुक्तस्य भावना नाचा भवयता शान्ति अशान्तस्य कुतः सुखम् इन्द्रियाणमि चरतां यन्मनो विधीयते तदस्य हरति प्रज्ञां वायुर्नाविभाम्बसि तस्मादस्य महाबाहो निगृहीतानि सर्वशः इन्द्रियाणीन्द्रियार्थभ्यः तस्य प्रज्ञा प्रतिष्ठिता या निशा सर्वभूतानां तस्यां जागृति संयमी यस्यां जागृति भूतानि नानिशा पश्यतो मुनेः आपूर्यमाणम् अचलं प्रतिष्ठं समुद्रमापा प्रविशन्ति यद्वत् तत्वत् कामह्यं प्रविशन्ति सर्वे न शान्तिमाप्नोति न कामकामी विहाय कामन्यः सर्वां पुमांश्चरति निःस्पृहः निर्ममो निरङ्कारः शान्तिमधिगच्छति एषा ब्राह्मी स्थितिः पार्थ नैनं प्राप्य विमुह्यति स्थित्वा सामन्तकालेऽपि ब्रह्मनिर्वाणं रुच्यति ओं तत्सदिति श्रीभगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुन संवादे सांख्ययोगो नाम द्वितीयोऽध्यायः। हरे कृष्णा हरे कृष्णा कृष्ण कृष्ण हरे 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 राम हरे राम राम हरे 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 कृष्णा कृष्ण हरे राम हरे राम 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 हरे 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 कृष्ण हरे कृष्ण। Yes, Nalini Mohan. Please unmute. हरे कृष्णा माता जी। Hare Krishna.
Shall I start, Mataji? Yes, yes. अतः कर्मयोगो नाम द्वितीयोऽध्याय। अर्जुन उवाच ज्यायति कर्मणस्ते ता बुद्धिर्जनार्दन तत्किं कर्मणि घोरे मां योजयसि केशव मामिश्रेणेव वाक्येन बुद्धिं मोहयसीव मे तदेकं वद निश्चित्य येन श्रेयोऽहमाप्नुयाम्। श्रीभगवानुवाच लोके द्विविधा निष्ठा या प्रोक्ता मया नघ ज्ञानयोगेन साङ्ख्यानां कर्मयोगेन योगिनाम् न कर्मणामनारम्भात् पुरुषश्नुते। Hare Krishna. Hare Krishna. You can off your video so that your audio will be clear. Maybe some connection problem is there. Yes. Now you can continue. Okay. Yes. Okay, Mataji. न कर्मणामनारम्भात् नैष्कर्म्यं पुरुषोऽश्नुते न च सन्न्यसनादेव सिद्धिं समधिगच्छति। न हि कश्चित् क्षणमपि जातु तिष्ठत्य कर्मकृत् कार्यते ह्यवशः कर्म सर्वप्रकृतिजैर्गुणैः कर्मेन्द्रियाणि संयम्य यस्ते मनः स्मरन् इन्द्रियार्थान् विमूढात्मा मिथ्याचारः स उच्यते। यस्विन्द्रियाणि मनसा नियम्यारभतेऽर्जुन कर्मेन्द्रियैः कर्मयोगम् असक्तः स विशिष्यते। नियतं कुरु कर्म त्वं कर्म ज्यायो ह्यकर्मणः शरीरयात्रापि च ते न प्रसिद्ध्येद कर्मणः। यज्ञार्थात् कर्मणोऽन्यत्र लोकोऽयं कर्म बन्धनः तदर्थं कर्म कौन्तेय मुक्तसङ्गः समाचर। सह यज्ञा प्रजा सृष्ट्वा पुरोवाच प्रजापतिः अनेन प्रसविष्यध्वम् एष वोऽस्त्विष्टकामधुक्। देवान् भावयताने देवा भावयन्तु वः परस्परं भावयन्तः श्रेयः परमवाप्स्यथ। इष्टान् भोगान् हि वो देवा दास्यन्ते यज्ञभाविताः तैर्दत्तान् प्रदायैभ्यो यो भुङ्क्तेस्तेन एव सः। यज्ञशिष्टासिनः सन्तो मुच्यन्ते सर्वकिल्बिषैः भुञ्जते ते त्वघं पापा ये पचन्त्यात्मकारणात्। अन्नात् भवन्ति भूतानि पर्जन्यादन्न संभवः। हरे कृष्ण। यज्ञात् भवति पर्जन्यो यज्ञः कर्म समुद्भवः कर्म ब्रह्मोद्भवं विद्धि ब्रह्माक्षर समुद्भवम्। तस्मात् सर्वगतं ब्रह्म नित्यं यज्ञे प्रतिष्ठितम्। एवं प्रवर्तितं चक्रं नानुवर्तयति यः अगायुरिन्द्रया रामो मोघं पार्थ स जीवति। हरे कृष्ण। यस्त्वात्मरतिरेव स्यात् आत्मतृप्तश्च मानवः आत्मन्येव च सन्तुष्टः तस्य कार्यं न विद्यते। नैव तस्य कृते नातो नाकृते नेह कश्चन न चास्य सर्वभूतेषु कश्चिदर्थव्यपाश्रयः। तस्मादसक्तः सततं कार्यं कर्म समाचर असक्तो ह्याचरन् कर्म परमाप्नोति पुरुषः। कर्म नैव हि संसिद्धिम् आस्थिता जनकादयः लोकसङ्ग्रहमेवापि सम्पश्यन् कर्तुमर्हसि। यद्यदाचरति श्रेष्ठः तत्तदेवेतरो जनः स यत्प्रमाणं कुरुते लोकोस्तदनुवर्तते। न मे पार्थास्ति कर्तव्यं त्रिषु लोकेषु किञ्चन नानवाप्तमवाप्तव्यं वर्त एव च कर्मणि। यदि ह्यहं न वर्तेयं जातु कर्मण्यतन्द्रितः मम वत्मानुवर्तन्ते मनुष्या पार्थ सर्वशः। उत्सीदेयुरिमे लोका न कुर्यां कर्म चेदहं शङ्करस्य च कर्ता स्याम् उपहन्यामि मा प्रजाः। सक्ता कर्मण्य विद्वांसो यथा कुर्वन्ति भारत कुर्याद् विद्वांस्तदा सक्तः चिकीर्षुर्लोकसङ्ग्रहम्। न बुद्धिभेदं जनयेत् अज्ञानां कर्म संगिनां जोषयेत् सर्वकर्माणि विद्वान् युक्तः समाचरन् प्रकृते क्रियमाणानि गुणैः कर्माणि सर्वशः अहंकार विमूढात्मा कर्ताहमिति मन्यते।
तत्त्ववित्तु महाबाहो गुणकर्म विभागयोः गुणगुणेषु वर्तन्ता इति मत्वा न सज्जते प्रकृतेर्गुणसम्मूढा सज्जन्ते गुणकर्मसु तान् कृत्स्नविदो मन्दान् कृत्स्नविन्न विचालयेत् मयि सर्वाणि कर्माणि सन्न्यस्याध्यात्मचेतसा निराशिर्निर्ममो भूत्वा युध्यस्व विगतज्वरः ये मे मतमिदं नित्यम् अनुतिष्ठन्ति मानवाः श्रद्धावन्तो वसूयन्तो मुच्यन्ते तेऽपि कर्मभिः ये त्वे तदभ्यसूयन्तो नानुतिष्ठन्ति मे मतम् सर्वज्ञानविमूढांस्तान् विद्धि नष्टान् चेतसः हरे कृष्ण सदृशं चेष्टते स्वस्य प्रकृतेर्ज्ञानवानपि प्रकृतिं यान्ति भूतानि निग्रहः किं करिष्यति इन्द्रियस्येन्द्रियस्यार्धे रागद्वेषौ व्यवस्थितौ तयोर्नवशमागच्छेत् तौ ह्यस्य परिपन्थिनौ श्रेयान् स्वधर्मो विगुणः परधर्मात् स्वनुष्ठितात् स्वधर्मे निधनं श्रेयः परधर्मो भयावहः अर्जुन उवाच अदकेन प्रयुक्तोऽयं पापं चरति पुरुषः अनिच्छन्नपि वार्ष्णेय बलादिव नियोजितः श्रीभगवानुवाच काम एष क्रोध एष रजोगुणसमुद्भवः महाशनो महापाप्मा विद्येनमिह वैरिणम् धूमेनाव्रियते वह्निः तदादर्शो मलेन च यथोल्पेनावृतो गर्भः तदा तेनेदमावृतम् आवृतं ज्ञानमेतेन ज्ञानिनो नित्यवैरिणा कामरूपेण कौन्तेय दुष्पूरेणेन येन च इन्द्रियाणि मनोबुद्धिः अस्याधिष्ठानमुच्यते एतैर्विमोहयत्येषा ज्ञानमावृत्य देहिनम् तस्मात् त्वमिन्द्रियाण्यादौ नियम्य भरतर्षभ पाप्मानं प्रजह्येनं ज्ञानविज्ञाननाशनम् इन्द्रियाणि पराण्याहुः इन्द्रियेभ्यः परं मनः मनसस्तु परा बुद्धिः यो बुद्धे परतस्तु सः एवं बुद्धे परं बुद्ध्वा संस्तभ्यात्मानमात्मना जहि शत्रुं महाबाहो कामरूपं दुरासदम् ॐ तत्सत् इति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे कर्मयोगो नाम तृतीयोऽध्यायः श्रीकृष्ण Hare Krishna, Hare Krishna, Krishna Hare Krishna Krishna Krishna, Krishna Krishna Hare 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 Ram Hare Ram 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 Hare Krishna Hare Krishna Hare Ram Hare Krishna Hare Krishna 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 Hare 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 Ram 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 Hare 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 Ram Hare Ram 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 Hare Yes, Deval, please unmute. Yes, Hare Krishna. अथ चतुर्थोऽध्यायः श्रीभगवानुवाच इमं विवस्वते योगं प्रोक्तवानहमव्ययम् विवस्वान् मनवे प्राह मनुरिक्ष्वाकवे ब्रवीत् एवं परम्परा प्राप्तम् इमं राजर्षयो विदुः सकालेनेह महता योगो नष्ट परन्तप स एवायं मया तेद्य योग प्रोक्ता पुरातनः भक्तोऽसि मे सखा चेति रहस्यं ह्येतदुत्तमम् अर्जुन उवाच अपरं भवतो जन्म परं जन्म विवस्वताः कथम् एतद्विजानीयं त्वं मदौ प्रोक्तवानिति श्रीभगवानुवाच बहुनि मे व्यतीतानि जन्मानि तव चार्जुन तान्यहं वेद सर्वाणि न त्वं वेद परन्तप
अजोऽपि सन् अव्ययात्मा भूतानामीश्वरोऽपि सन् प्रकृतिं स्वामभीष्टाय सम्भवाम्यात्ममायया यदा यदा हि धर्मस्य ग्लानिर्भवति भारत अभ्युत्थानामधर्मस्य तदात्मानं सृजाम्यहम् परित्राणाय साधूनां विनाशाय च दुष्कृतां धर्म संस्थापनार्थाय संभवामि युगे युगे जन्म कर्म च मे दिव्यम् एवं यो वेति तत्त्वतः त्यक्त्वा देहं पुनर्जन्म नैति मामेति सोऽर्जुन वित्तराग भय क्रोधा मन्मया मामुपाश्रिताः बहवो ज्ञान तपसा पूता मद्भावमागताः ये यथा मां प्रपद्यन्ते तांस्तथैव भजाम्यहम् मम वर्त्मानुवर्तन्ते मनुष्या पार्थ सर्वशः काङ्क्षन्तः कर्मणां सिद्धिं यजन्त इह देवताः क्षिप्रं हि मानुषे लोके सिद्धिर्भवति कर्मजा चातुर्वर्ण्यं मया सृष्टं गुणः कर्म विभागशः तस्य कर्तारमपि मां विद्यः कर्तारमव्ययम् न मां कर्माणि लिम्पन्ति न मे कर्म फले स्पृहा इति मां योऽभिजानाति कर्माभिर्न स बध्यते एवं ज्ञात्वा कृतं कर्म पूर्वैरपि मुमुक्षुभिः कुरु कर्मैव तस्मात् त्वं पूर्वै पूर्वतरं कृतं किं कर्म किम् अकर्मेति कवयोऽप्यत्र मोहिताः तत्ते कर्म प्रवक्ष्यामि यज्ञात्वा मोक्ष्यसे शुभात् कर्मणो ह्यपि बोद्धव्यं च विकर्मणः अकर्मणश्च बोद्धव्यं गहना कर्मणो गतिः कर्मण्यः कर्म यः पश्येद कर्मणि च कर्म यः स बुद्धिमान् मनुष्येषु स युक्तः कृत्स्न कर्मकृत् यस्य सर्वे समारंभाः कामसङ्कल्पवर्जिताः ज्ञानाग्निदग्धकर्माणं तं माहुः पंडितं बुधाः त्यक्त्वा कर्मफलसङ्गं नित्यतृप्तो निराश्रयः कर्मण्यभिप्रवृत्तोऽपि नैव किञ्चित् करोति सः निराशीर्यत चित्तात्मा त्यक्त सर्वपरिग्रहः शारीरं केवलं कर्म कुर्वन्नाप्नोति किल्बिषम् यत्र चालाभसन्तुष्टः द्वन्द्वातीतो विमत्सरः सम्मसिद्धौ वसिद्धौ च कृत्वापि न निबध्यते गतसङ्गस्य मुक्तस्य ज्ञानावस्थितचेतसाः यज्ञायाचरतः कर्म समग्रं प्रविधीयते ब्रह्मार्पणं ब्रह्महविः ब्रह्माग्नौ ब्रह्मणाहुतं ब्रह्मैव तेन गन्तव्यं ब्रह्म कर्म समाधिना दैवमेवापरे यज्ञं योगिनः पर्युपासते ब्रह्माज्ञावपरे यज्ञं यज्ञेनैवोपजौवति श्रोत्रादीनिन्द्रियाण्यन्ये संयमाग्निषु जुह्वति शब्दादीन् विषयानन्य इन्द्रियाग्निषु जुह्वति सर्वानिन्द्रियकर्माणि प्राणकर्माणि चापरे आत्मसंयम्य योगाग्नौ जुह्वति ज्ञानदीपिते द्रव्ययज्ञस्तपो यज्ञ योगयज्ञस्तथा परे स्वाध्यायज्ञानयज्ञश्च यतयः संशितवृत्ताः अपने जुवति प्राणं प्राणे पानं तथा परे प्राणपान गतिरुद्ध्वा प्राणायाम प्रपरायणाः
अपरे नियताहारः प्राणान् प्राणेषु जुह्वति सर्वेप्येते यज्ञविदः यज्ञक्षपितकल्मषाः यज्ञशिष्टामृता भुजः यान्ति ब्रह्म सनातनम् नायं लोकोऽस्त्ययज्ञस्य कुतोऽन्य कुरु सत्तमा एवं बाहुविधा यज्ञा वितता ब्रह्मणो मुखे कर्मजान् विद्धितान् सर्वान् एवं ज्ञात्वा विमोक्ष्यसे श्रेयान् द्रव्यमयाद् यज्ञः ज्ञानयज्ञा परन्तप सर्वं कर्माखिलं पार्थ ज्ञाने परिसमाप्यते तद्विद्धि प्रणिपातेन परिप्रश्नेन सेवया उपदेक्ष्यांति ते ज्ञानं ज्ञानिनस्तत्त्वदर्शिनाः यज्ञात्वा न पुनर्मोहम् एवं यास्यसि पाण्डव येन भूतन्यशेषाणि द्रक्ष्यस्यास्मन्यथोऽयमयि अपि चेदसि पापेभ्यः सर्वेभ्यः पापकृत्तमः सर्वं ज्ञानप्लवेनैव वृजीनां सन्तरिष्यसि यथेधांसि समिद्धोऽग्निः भस्मसात् कुरुतेऽर्जुन जागनाग्निः सर्वकर्माणि ज्ञानाग्निः सर्वकर्माणि भस्मसात् कुरुते तथा न हि ज्ञानेन सदृशं पवित्रम् इह विद्यते तत्स्वयं योगसंसिद्धः कालेनात्मनि विन्दति श्रद्धवान् लभते ज्ञानं तत्परः संयतेन्द्रियः ज्ञानं लब्ध्वा परां शान्तिम् अचिरेणाधिगच्छति अज्ञाश्चाश्रद्धधानाश्च संशयात्मा विनश्यति नायं लोकोऽस्ति न परः न सुखं संशयात्मनः योगसन्न्यस्तकर्माणं ज्ञानसञ्छिन्न संशयम् आत्मवन्तं न कर्माणि निबध्नन्ति धनञ्जय तस्मादज्ञानसम्भूतं हृत्स्थानं ज्ञानसिनात्मनः चित्त्वैनं संशयं योगम् आतिष्ठोत्तिष्ठ भारत ओम तत्सत् इति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्म विद्यायां योगशास्त्रे श्रीकृष्ण अर्जुन संवादे ज्ञान कर्म संन्यास योगो नाम हरे कृष्ण हरे कृष्ण हरे कृष्ण हरे कृष्ण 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 हरे राम हरे राम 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 हरे राम हरे राम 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 हरे हरे राम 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 हरे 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 राम हरे राम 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 हरे राम हरे राम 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 हरे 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 Yes, Alpa God, please unmute. हरे कृष्ण माताजी। हरे कृष्ण। ओम श्री परमात्मने नमः। अथ पंचमोऽध्यायः। अर्जुन उवाच संन्यास कर्मणा कृष्ण पुनर्योगं च शंससि। हरे कृष्ण। Yes, continue, please. संन्यासं कर्मणा कृष्ण पुनर्योगं च शंससि। यच्छ्रेय एतयोरेकं तन्मे ब्रूहि सुनिश्चितम्। श्रीभगवानुवाच संन्यासकर्मयोगश्च निःश्रेयसकरा बुभो तयोस्तु कर्म संन्यासात् कर्मयोगो विशिष्यते। Can you please check your audio? Can you please check your audio? So it's the voice is bit low. You can. Yeah. Yes, Mataji. Yeah. Hare Krishna. No, now it's not clear. No, it's not clear. Voice is not clear. You can remove the earphone and you can start reciting. Maybe Yes, Hare Krishna. Ha. Is it well? Yeah. ज्ञेयसो नित्यसंन्यास
Yes, Mataji. Yes, you can continue. ज्ञेय संन्यासी यो न द्वेष्टि न काङ्क्षति निर्द्वन्द्वो हि महाबाहो सुखं बन्धात् प्रमुच्यते साङ्ख्ययोगो पृथक् बाला प्रवदन्ति न पण्डिताः एकमप्यास्थितः सम्यक् उभयोर्विन्दते फलम् यत् साङ्ख्ये प्राप्यते स्थानं तद्योगैरपि गम्यते एकं साङ्ख्य च योगं च यः पश्यति स पश्यति संन्यासस्तु महाबाहो दुःखमाप्तु योगतः योगयुक्तो मुनिर्ब्रह्म न चिरेणाधिगच्छति योगयुक्तो विशुद्धात्मा विजितात्मा जितेन्द्रियः सर्वभूतात्मा भूतात्मा कुर्वन्नपि न लिप्यते नैव किञ्चित् करोमीति युक्तो मन्येत भवेत् पश्य शृण्वन् स्पृशन् शीघ्रन् अश्नो गच्छन् स्वपन् श्वसन् प्रलोभन् गुणन् उन्मिषन् निमिषन्नपि इन्द्रियाणीन्द्रियार्थेषु वर्तन्त इति धारयन् ब्रह्मण्याधाय कर्माणि सङ्गत्यक्त्वा करोति यः लिप्यते न स पापेन पद्मपत्रमिवाम्भसा कायेन मनसा बुद्ध्या केवलैरिन्द्रियैरपि योगिनः कर्म कुर्वन्ति सङ्गत्यक्त्वात्मशुद्धये युक्तः कर्मफलं त्यक्त्वा शान्तिमाप्नोति नैष्ठिकीम् अयुक्तं कामकारेण फले सक्तो निबध्यते सर्वकर्माणि मनसा सन्न्यस्यास्ते सुखं वशी नवद्वारे पुरे देहि नैव कुर्वन्न कारयन् न कर्तृत्वं न कर्माणि लोकस्य सृजति प्रभु न कर्म फलसंयोगं स्वभावस्तु प्रवर्तते नादत्ते कस्यचित् पापं न चैव सुकृतं विभो अज्ञानेवावृतं ज्ञानं तेन मुह्यन्ति जन्तवः ज्ञानेन तु तदज्ञानं येषानाशिततात्मनः तेषामादित्यवज्ञानं प्रकाशयति तत्परम् तद्बुद्ध्यस्तदात्मानस्तन्निष्ठास्तत्परायणा गच्छन्त्य पुनरावृत्तिं ज्ञाननिर्धूतकल्मषा विद्या विनय संपन्ने ब्राह्मणे गविहस्तिनि शुनि चैव श्वपाके च पंडिता समदर्शिनो इहेव त्यजितः सर्गो येषा साम्ये स्थितं मनः निर्दोषं हि समब्रह्म तस्मात् ब्रह्मणि ते स्थिता न प्रहर्षेत् प्रियं प्राप्य नोद्विजेत् प्राप्य चाप्रितं प्राणापानसमो कृत्वा नासाभ्यन्तचारिणो स्थिरबुद्धिरसम्मूढो ब्रह्मविद् ब्रह्मणि स्थितः बाह्यस्पर्शेष्वसक्तात्मा विन्दयत्मात्मनि यत्सुखं स ब्रह्मयोगयुक्तात्मा सुखमक्षयमश्नुते ये हि संस्पर्शजा भोगा दुःख योनय एव ते आद्यन्तवन्त कौन्तेय न तेषु रमते बुध शक्नोति हैव यस्तोढुं प्राक्शरीरविमोक्षणात् कामक्रोधोद्भवं वेगं स युक्त स सुखी नर योऽन्तसुखोऽन्तरारामस्तथान्तर्ज्योतिरेव य स योगी ब्रह्मण निर्वाणं ब्रह्मभूतोऽधिगच्छति लभन्ते ब्रह्म निर्वाणमृषय क्षीणकल्मषा छिन्नद्वैधायतात्मानो सर्वभूतहिते रता कामक्रोध वियुक्ताना यतिना यतचेतसाम् अभीतो ब्रह्म निर्वाणं वर्तते विदितात्मनां स्पर्शान् कृत्वा बहिर्बाह्यांश्चक्षुष्वश्चैवान्तरे भ्रुवो प्राणापानसमो कृत्वा नासाभ्यन्तरचारिणो
तरचारिणो यतेन्द्रियमनोबुद्धिर्मुनिर्मोक्षपरायण विगतेच्छाभयक्रोधो य सदा मुक्त एव सः भोक्तारं यज्ञतपसा सर्वलोकमहेश्वरम् सुहृदं सर्वभूतानां ज्ञात्वा मा शान्तिरुच्यते। ओम तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्याया योगशास्त्रे श्रीकृष्णार्जुन संवादे कर्मसन्न्यासयोगो नाम पंचमोऽध्यायः। हरे कृष्णा हरे कृष्णा हरे कृष्ण हरे कृष्ण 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 हरे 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 राम हरे राम राम हरे राम राम हरे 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 राम कृष्ण हरे कृष्ण राम कृष्ण कृष्ण हरे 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 राम हरे राम राम हरे कृष्ण हरे कृष्ण हरे कृष्ण राम हरे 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 राम राम हरे हरे राम राम हरे राम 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 हरे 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 राम राम हरे हरे कृष्ण हरे हरे राम राम Yes, Shaila Mataji, please unmute. हरे कृष्ण माताजी हरे कृष्ण Yes, Mataji. अथ षष्ठोऽध्यायः आत्मसंयोगज्ञानयोगः श्रीभगवान् उवाच अनाश्रितकर्मफलं कार्यं कर्म करोति यः स सन्न्यासी च योगी च न निरग्निर्ण्य च क्रियः Hare Krishna यं Mataji. Mataji, सन्न्यास ಸ್ವಲ್ಪ ಜೋರಾಗಿ ಓದಿ ಕೇಳ್ತಾ ಇಲ್ಲ ओके ಸ್ವಲ್ಪ ओके ಜೋರಾಗಿ यं सन्न्यासमिति प्राहुः योगं तं विद्धि पाण्डव विडियो आफ् माडु ओके यं सन्न्यासमिति प्राहुः योगं तं विद्धि पाण्डव न ह्यासन्न्यस्तसङ्कल्पो योगी भवति कश्चन अरुरोक्षुर्मुनेर्योगं कर्म कारणमुच्यते योगरूढस्य तस्यैव क्षमा कारणमुच्यते यदा हीनेन्द्रियार्थेषु न कर्मस्वनुसज्जते सर्वसङ्कल्पसन्न्यासी योगरूढस्तदोच्यते उद्धरेदात्मनात्मानं नात्मानम् अवसादयेत् आत्मैव ह्यात्मनो बन्धुः आत्मैवरिपुरात्मना बन्धुरात्मात्मनस्तस्य येन तैवात्मना जितः अनात्मनस्तस्तु शत्रुत्वे वर्तेतात्मैव शत्रुवात् जितात्मनः प्रशान्तस्य परमात्मा समाहितः शीतोष्णो सुखदुःखेषु तथा मानपमानयोः ज्ञानविज्ञानतृप्तात्मा कूटस्थो विजितेन्द्रियः युक्त इत्युच्यते योगी समालोष्टकाञ्चना सुहृन्निद्रायुदासीन मध्यस्थद्वेष्यबन्धुषु साधुष्वपि च पापेषु समबुद्धिर्विशिष्यते योगी युञ्जीत सततम् आत्मानं रहसि स्थितः एकाकीयत चित्तात्मा निराशीर परिग्रहः शुचौ देशे प्रतिष्ठाप्य स्थिरमासनमात्मनः नात्युच्छित्र नातिनीचं शैलाजीनाकुशोत्तरम् तत्रैकाग्रं मनः कृत्वा यतचित्तेन्द्रियक्रियः उपाविश्वासने युञ्ज्य योगमात्मा विशुद्धये समं कायाशिरो ग्रीवं धारयन्नचला सम्प्रेक्ष्य नासिकाग्रस्वं दिशाश्वानावलोकयन् प्रशान्तात्मा विगतभिः ब्रह्मचारी व्रते स्थितः मनः संयम्य मच्चित्तो युक्तः आसीत मत्परः युञ्जन्नेवं सदात्मानं योगी नियतमानसः शान्तिनिर्वाणपरामां मत्संस्थामधिगच्छति न त्यनश्नस्तु योगोऽस्ति न चैकान्तमश्नतः न चाति स्वप्नशीलस्य जाग्रतो नैव चार्जुन युक्तहारविहारस्य युक्तचेष्टस्य कर्मसु युक्तस्वप्नावबोधस्य योगो भवति दुःखः यदा विनियतं चित्तम् आत्मनैवातिष्ठते निःस्पृह कामभ्योः युक्त इत्युच्यते तदा यथा दीपो निवातस्थः नेङ्गते सोपमा स्मृता
योगिनो यतचित्तस्य युञ्जतो योगमात्मनः। यत्र परामते चित्तं निरुद्धं योगसेवया यत्र चैवात्मनात्मानं पश्यन्नात्मनि तुष्यति। सुखमात्यन्तिकं यतद् बुद्धिग्राह्यमतीन्द्रियं वेत्ति यत्र न चैवायं स्थितश्चलति तत्त्वतः। यं लब्ध्वा चापरं लाभं मन्यते नाधिकं ततः। यस्मिन् स्थितो न दुःखेन गुरुणापि विचाल्यते तं विद्यत् सुखसंयोगः योगसञ्चितमं न निश्चयेन युक्तव्यो योगनिर्विण्णचेतसा। सङ्कल्पान् प्रभवान् कामान् त्यक्त्वा सर्वनशेषतां मनस्सैन्द्रियग्रामं विनिमय्यां समन्ततः। शनैरुपरमेतु बुद्ध्यधृति गृहीताय आत्मसंस्थं मनः कृत्वा न किञ्चिदपि चिन्तयेत्। यतो यतो निश्चरति मनश्चञ्चलमस्थिरं ततस्तो नियमैतात् आत्मनैवावशं नयेत्। प्रशान्तमनसं हीनां योगिनां सुखमुत्तमम् उपैति शान्तरजसं ब्रह्मभूतं कल्मषम्। युञ्जन् एवं सदात्मनां योगी विगतं कल्मषः सुखेन ब्रह्म संस्पर्शम् अत्यन्तं सुखमश्नुते। सर्वभूतास्तमात्मानं सर्वभूतानि चात्मनि ईक्षते योगयुक्तात्मां सर्वत्र समदर्शन। यो मां पश्यति सर्वत्र सर्वं च मयि पश्यति तस्याहं न प्रणश्यामि स च मे न प्रणश्यति। सर्वभूतस्थितं यो मां भजत्येकत्वमास्थितः सर्वथा वर्तमानोऽपि स योगी मयि वर्तते। आत्मा पवेन सर्वत्र समं पश्यति यो अर्जुन सुखं वा यदि वा दुःखं स योगी परमो मतः। अर्जुन उवाच योऽयं योगस्त्वया प्रोक्तः सामेन मधुसूदन एतस्याह न पश्यामि चञ्चलत्वात् स्थितं स्थिरां। चञ्चलं हि मनः कृष्ण प्रमाथि बलवद्दृढं तस्याहं निग्रहं मन्ये वायोरिव दुष्करम्। असंशयं महाबाहु मनो दुर्निग्रहं चलम् अभ्यासेन तु कौन्तेय वैराणागेण च गृह्यते। असंयतात्मना योगे दुष्प्राप इति नेमति वश्यात्मन तु यतता शक्यो वाप्तुमुपायतः। अर्जुन उवाच अयति श्रद्धयोपायतो योगच्चालितमानस अप्राप्य योग संसिद्धिं कां गतिं कृष्ण गच्छति। कच्छिन्नो भयविभ्रष्टः छिन्नाभ्रमि च नश्यति। अप्रतिष्ठो महाबाहो विमूढो ब्राह्मणपति एतन्मे संशयं कृष्ण चेत्तुमर्हस्य शेषतः। त्वदन्या संशयस्यास्य चेत्ता साह्युपपद्यते। श्रीभगवानुवाच पार्थनेवेह नामुत्र विनाशस्तस्य विद्यते न हि कल्याणकृत् कच्चित् दुर्गतिं तात गच्छति। प्राप्य पुण्याकृतां लोकान् उषित्वा शाश्वती समः शुचीनां श्रीमतां गेहे योगभ्रष्टो विजायते। अथवा योगिनामेव कुले भवति धीमताम् एतद्धि दुर्लभतरं लोके जन्मान ईदृशम्। तत्र तं बुद्धिसंयोगं लभते पौर्वदेहिकं यथा ते च ततो भूयः संसिद्धौ कुरु नन्दन। पूर्वाभ्यासेन तेनैव ह्रियते ह्यवशोऽपि सः जिज्ञासुरपि योगस्य शब्दब्रह्माति वर्तते। प्रयत्नाद्यतमानस्तु योगी संशुद्ध किल्बिषः अनेकजन्म संसिद्धा यतो याति परागतिम्। तपस्विभ्योऽधिको योगी ज्ञानिभ्योऽपि मतोऽधिकः कर्मिभ्यश्चाधिको योगी तस्माद् योगी भवार्जुन। योगिनामापि सर्वेषां
मद्गतेनान्तरात्मना श्रद्धावान् भजते यो मां समे युक्ता तमो मतः। ओम तत्सत् इति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्याया योगशास्त्रे श्रीकृष्णार्जुन संवादे आत्मसंयम नाम षष्ठोऽध्यायः। हरे कृष्ण माता। हरे कृष्ण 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 हरे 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 राम हरे राम कृष्ण राम राम हरे हरे राम हरे हरे कृष्णा हरे कृष्णा कृष्ण कृष्णा हरे हरे कृष्ण राम राम हरे राम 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 हरे हरे राम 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 हरे राम हरे राम राम हरे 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 कृष्ण कृष्ण हरे कृष्ण हरे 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 राम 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 हरे हरे। Yes, Meera Puneet, please unmute. हरे कृष्ण माताजी। हरे कृष्ण। अथ सप्तमोऽध्यायः श्रीभगवानुवाच मय्यासक्तमनः पार्थ योगं युञ्जन्मदाश्रया असंशयं समग्रं यथा ज्ञास्यसि हरे कृष्ण। ಮೀರಾ ಹರೇ ಕೃಷ್ಣ. ಎರಡೆರಡು ಡಿವೈಸ್ ಯೂಸ್ ಮಾಡ್ತಾ ಇದ್ದೀರಾ? ಮಾತಾಜಿ ಹಾಗಾದ್ರೆ ಇಯರ್ಫೋನ್ ತೆಗೆದು ಬಿಡಿ. ವಾಯ್ಸ್ ಕ್ಲಿಯರ್ ಬರ್ತಾ ಇಲ್ಲ, ಎಕೋ ಬರ್ತಾ ಇದೆ. ಈಗ ಮಾತಾಜಿ ಹಾ, ಈಗ ಕಂಟಿನ್ಯೂ ಮಾಡಿ. ಶ್ರೀ ಭಗವಾನ್ ಇಲ್ಲ, ಮೆಲ್ಲ ಕೇಳ್ತಾ ಇದೆ ವಾಯ್ಸ್. ಇಯರ್ಫೋನ್ ತೆಗೆದು ಬಿಡಿ. ಶ್ರೀ ಭಗವಾನುವಾಚ. ಬರ್ತಿಲ್ವಲ್ಲ ಮಾತಾಜಿ? ಹರೇ ಹರೇ ಕೃಷ್ಣ. ಇಯರ್ಫೋನ್ ತೆಗೆದ್ಬಿಟ್ಟು ಮೊಬೈಲ್ ನ ಹತ್ರ ಇಟ್ಕೊಂಡು ಹೇಳಿ. ಮೊಬೈಲ್ ಲಾಗಿನ್ ಆಗಿಲ್ಲ, ಲ್ಯಾಪ್ಟಾಪ್ ಆಗಿದೆ. ಪರವಾಗಿಲ್ಲ, ಕಂಟಿನ್ಯೂ ಮಾಡಿ, ಬಟ್ ಜೋರಾಗಿ ಹೇಳಿ. ಎಕೋ ಬರ್ತಾ ಇದೆ, ಸೌಂಡ್ ಬರ್ತಾ ಇದೆ ಅದಕ್ಕೆ. ಹರೇ ಕೃಷ್ಣ. ಇಷ್ಟ ಹೇಳ್ಬೋದಾ? ಎಸ್. ಶ್ರೀ ಭಗವಾನುವಾಚ ಮಯ್ಯಾಸಕ್ತಮನಃ ಪಾರ್ಥ ಯೋಗಂ ಯುಂಜನ್ಮದಾಶ್ರಯ. ಏನೋ ಸೌಂಡ್ ಬರ್ತಾ ಇದೆ ಬ್ಯಾಕ್ ಗ್ರೌಂಡ್, ಸ್ವಲ್ಪ ಚೆಕ್ ಮಾಡಿ. ನೀವು ಇಯರ್ಫೋನ್ ನ ತೆಗಿಯಕ್ಕಾಗಲ್ವಾ? ಇಲ್ಲ, ಮೈಕ್ ಮಾತಾಜಿ ಅದನ್ನ ತೆಗೆದು ಬಿಡಿ. ಅದನ್ನ ಡೈರೆಕ್ಟ್ ಆಗಿ ಹೇಳಿ. ಸೆಟ್ಟಿಂಗ್ಸ್ ಮಾಡ್ಬೇಕು. ನನ್ನ ಮೊಬೈಲ್ ಹೆಡ್ಫೋನ್ ಹಾಕಿದ್ರಲ್ಲ, ಅದನ್ನ ತೆಗೀರಿ ಅಂದೆ, ಯಾಕಂದ್ರೆ ಅದು ಎಕೋ ಬರ್ತಾ ಇದೆ. ಕೇಳ್ತಾ ಇಲ್ಲ, ಏನು ಕೇಳ್ತಾ ಇಲ್ಲ. ಹರೇ ಕೃಷ್ಣ, ಸ್ವಲ್ಪ ಬೇಗ ಮಾಡಿ. ಓಕೆ, ಕಂಟಿನ್ಯೂ ಮಾಡಿ. ಹೀಗೆ ಇದ್ದೀರಾ ಹಾಗೆ ಕಂಟಿನ್ಯೂ ಮಾಡಿ. ಟೈಮ್ ಆಗ್ತಾ ಇದೆ. ಕೇಳ್ತಾ ಇಲ್ಲ ವಾಯ್ಸ್. ಈಗ ಕಂಟಿನ್ಯೂ ಮಾಡಿ. ಭಗವಾನುವಾಚ ಮಯ್ಯಾಸಕ್ತಮನಃ ಪಾರ್ಥ ಯೋಗಂ ಯುಂಜನ್ಮದಾಶ್ರಯ असंशयं समग्रं यथा ज्ञास्यसि तच्छृणु ज्ञानं तेऽहं सविज्ञानम् इदं यच्छास्म्यशेषतः यज्ञात्वा नेह भूयो ज्ञातं यमवशिष्यते मनुष्याणां सहस्रेषु कश्चिद् यततिष्ठितये यततामपि सिद्धानां कश्चिन्मां वेत्ति तत्त्वता भूमिरापो नलो वायु खं मनो बुद्धिरेव च अहङ्कार इति यं मे भिन्ना प्रकृतिरस्तदा अपरेयानि तस्तन्ना प्रकृतिं विद्धि मे परां जीवभूतं महाभायो ययेदं धार्यते जगत् एतद्योनीनि भूतानि सर्वाणीत्युपधारय अहं कृत्स्नस्य जगतः प्रभवः प्रलयस्तथा मत्तः परतरं नान्यत् किञ्चिदस्ति धनञ्जय
मयि सर्वमिदं स्तोत्रम् सूत्रे मणिगणा इव रसोऽहमप्सु कौन्तेय प्रभास्मि शशिसूर्ययो प्रणवः सर्ववेदेषु शब्दके पौरुषं दृशु पुण्यो गन्धपृथिव्यां च तेजश्चास्मि विभावसौ जीवनं सर्वभूतेषु तपश्चास्मि तपस्विषु बीजमां सर्वभूतानां विद्धि पार्थ सनातनं बुद्धिर्बुद्धिमतामस्मि तेजस्तेजस्विनामहं बलं बलवतां चाहं कामरागविवर्जितं धर्माविरुद्धभूतेषु कामोऽस्मि भरतर्षभ ये चैव सात्विका भावा राजसास्तामशाश्चसे स्मत्तये वेति तां विद्धि न त्वहं तेषु ते मयि त्रिगुणमये भावै रेभि सर्वमिदं जगत् मोहितं नाभिजानाति मामेभ्यः परमव्ययम् दैवी ह्येष गुणमयी मम माया दुरात्यया मामेव ये प्रपद्यन्ते मायामेतां तरन्ति ते न मां दुष्कृतिनो मूढा प्रपद्यन्ते नराधमा मायया प्रहृता ज्ञाना आसुरं भावमाश्रिता चतुर्विधा भजन्ते मां जनाः सुकृतिनोऽर्जुन आर्तो जिज्ञासुरार्थी ज्ञानी च भरतर्षभ तेषां ज्ञानि नित्ययुक्ता एव भक्तिर्विशिष्यते प्रियो हि ज्ञानिनोत्यर्थम् अहं स च मम प्रिया उदार सर्व एवैते ज्ञानी त्वात्वैव मे मतम् आस्तिकः स हि युक्तात्मा मामेवानुत्तमां गतिं बहूनां जन्मनामन्ते ज्ञानवान् मां प्रपद्यते वासुदेवः सर्वमिति समहात्मा सुदुर्लभः कामैस्तैस्तैर्हतज्ञाना प्रपद्यन्ते न्यदेवता तं तं नियममास्थाय प्रकृत्या नियता स्वया यो यो याम्यन्तनुभक्तं श्रद्धयार्चितुमिच्छति तस्य तस्याचलं श्रद्धां तामेव विदधामृतं गृहं सतया श्रद्धया युक्ता तस्याराधनमीहते लभते च कः कामान् मय्येव विहितान् हितान् अन्तवन्तो फलं तेषां तद्भक्त्यल्पमेधसां देवान् देवयजो यान्ति मद्भक्ता यान्ति मामपि अव्यक्तं व्यक्तिमापन्नं मन्यन्ते मामबुद्धयः परं भावम् अजातन्तो मम व्ययम् अनुत्तमम् नाहं प्रकाश सर्वस्य योगमाया समावृता मूढो यः नाभिजानाति लोको मामजनव्ययम् वेदाहं समतीतानि वर्तमानानि चार्जुन भविष्याणि च भूतानि मां तु वेद न कश्चन
इच्छाद्वेषसमुत्थेन द्वन्द्वमोहेन भारत सर्वभूतानि सम्मोहं सर्गे यान्ति परन्तप येषां त्वन्तगतं पापं जनानां पुण्यकर्मणां ते द्वन्द्वमोहनिर्मुक्ता भजन्ते मां दृढव्रताम् जरामरणमोक्षाय मामाश्रित्य यतन्ति ये ते ब्रह्मा तद्विदुर्कृत्स्ना मध्यात्मं कर्म चाखिलम् साधिभूतादिदैवं मां साधियज्ञं च ये विदु प्रयाणकालेऽपि च मां ते विदुर्युक्तचेतसा। ॐ तत्सदिति श्रीमद्भगवद्गीता उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुन संवादे ज्ञानविज्ञानयोगो नाम सप्तमोऽध्यायः। हरे कृष्ण हरे कृष्ण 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 हरे कृष्ण हरे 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 राम हरे राम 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 हरे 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 राम हरे राम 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 हरे हरे कृष्ण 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 हरे हरे राम हरे राम हरे कृष्ण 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 हरे हरे राम हरे राम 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 हरे हरे। राम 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 हरे हरे। Yes, Lipsa Mahapatro, please unmute. हरे कृष्ण हरे कृष्ण। Yes, Mataji, you can start. ओम श्री परमात्मने नमः। अथ अष्टमोऽध्यायः। अर्जुन उवाच किं तद् ब्रह्म किम् अध्यात्मं किं कर्म पुरुषोत्तम अधिभूतं च किं प्रोक्तम् अधिदैवं किम् उच्यते अधियज्ञः कथं कोत्र देहेऽस्मिन् मधुसूदन प्रयाणकाले च कथं ज्ञेनोऽसि नियतात्मभिः। श्रीभगवानुवाच अक्षरं ब्रह्म परमं स्वभावोऽध्यात्मम् उच्यते भूतभावोद्भवाकरो विसर्गः कर्म संजितः अधिभूतं शरो भावः पुरुषश्चाधिदैवतम् अधियज्ञोऽहमेवात्र देहे देहे भृतां पर अन्तकाले च मामेव स्मरन् मुक्त्वा कलेवरं यः प्रयाति स मद्भावं याति नस्तत्र संशयः। यं यं वापि स्मरन् भावं त्यजन्त्यन्ते कलेवरं तं तमेवैति कौन्तेय सदा तद्भावभावितः। तस्मात् सर्वेषु कालेषु ममानुस्मर उद्ध्य च मय्यर्पिता मनो बुद्धिर्मामेवि सस्य संशयः। अभ्यासयोगयुक्तेन चेतसा नान्यगामिना परमं पुरुषं दिव्यं याति पार्थानुचिन्तयान्। कविं पुराणाम् अनुशासितारम् अणोरणीयां समनुस्मरेद्यः सर्वस्य दातारमचिन्त्य रूपम् आदित्यवर्णं तमसः परास्तात् प्रयाणकाले मनसाचलेन भक्त्या युक्तो योगबलेन चैव भ्रुवोर्मध्ये प्रणमावेक्ष सम्यक् स तं परं पुरुषम् उपेति दिव्यम्। यत् अक्षरं वेदविदो वदन्ति विसन्ति यत् यतयो वीतरागः यत् इच्छन्तो ब्रह्मचर्यं चरन्ति तत्ते पदं संग्रहेण प्रवक्ष्ये। सर्वद्वाराणि संयम्य मनोहृदि निरुध्य च मृध्याध्यात्मनः प्राणाम् आतिष्ठो योगधारणाम्। ओम इत्येकाक्षरं ब्रह्म व्याहरण ममनुस्मरन् यः प्रयाति त्यजन् देहं स याति परमां गतिम्। अनन्यचेतः सततं यो मां स्मरति नित्यशः
तस्याहं सुलभः पार्थ नित्ययुक्तस्य योगिनः मामुपेत्य पुनर्जन्म दुःखालयं अशाश्वतं नाप्नुवन्ति महात्मानः संसिद्धिं परमां गताः। ब्रह्मा भुवना लोकाः पुनरावर्तिनोऽर्जुन मामुपेत्य तु कौन्तेय पुनर्जन्म न विद्यते सहस्रयुगपर्यन्तम् अहर्यत् ब्रह्मणो विदुः रात्रिं युगसहस्रान्तां ते होरात्रविदो जनाः अव्यक्ताद्व्यक्तः सर्वः प्रभावन्त्याः रागमे रात्र्यागमे प्रलीयन्ते तत्रैवाव्यक्तसंज्ञके भूतग्रामः स पाया स इवायां भूत्वा भूत्वा प्रलीयते रात्र्यागमे वशः पार्थ प्रभवत्यः रागमे परस्तस्मात् भावोऽन्यो अव्यक्तो व्यक्तत् सनातनः यः स सर्वेषु भूतेषु नश्यत्सु न विनश्यति अव्यक्तोऽक्षर इत्युक्तस्तमाहुः परमां गतिं यं प्राप्य न निवर्तन्ते तद्धाम परमं मम पुरुषः स परः पार्थ भक्त्या लभ्यस्त्वनन्यया यस्यन्तस्तानि भूत्यानि येन सर्वम् इदं ततं यत्र काले त्वनावृत्तिम् आवृत्तिं चैव योगिनः प्रयाता यान्ति तं कालं वक्ष्यामि भरतर्षभ अग्निर्ज्योतिरः शुक्लः षण्मासा उत्तरायणां तत्र प्रयात गच्छन्ति ब्रह्मा विदो जनाः धूमो रात्रिस्तथा कृष्ण षण्मासा दक्षिणायनं तत्र चन्द्रामसं ज्योतिर्योगी प्राप्य निवर्तते शुक्ला कृष्णे गति ह्येते जगतः शाश्वते मते एकाया यात्यनावृत्तिम् अन्यया वर्तते पुनः नैते श्रुति प्रार्थजनान् योगी मुह्यति कश्चन तस्मात् सर्वेषु कालेषु योगो युक्तो भवार्जुन वेदेषु यज्ञेषु तपःसु चैव दानेषु यत् पुण्यफलं प्रदिष्टम् अत्येति तत्सर्वमिदं विदित्वा योगी परं स्थानम् उपेति चाद्यम् ओम तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्म विद्यायां योगशास्त्रे श्रीकृष्ण अर्जुन संवादे अक्षर ब्रह्मो योगो नाम अष्टमोऽध्यायः। हरे कृष्णा हरे कृष्णा कृष्ण कृष्ण हरे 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 राम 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 हरे हरे कृष्ण कृष्ण राम राम हरे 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 कृष्ण हरे कृष्ण हरे कृष्ण हरे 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 राम हरे राम राम हरे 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 कृष्ण कृष्ण हरे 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 राम राम हरे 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 कृष्ण कृष्ण हरे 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 राम राम हरे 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 कृष्ण कृष्ण हरे कृष्णा। डॉक्टर सुनीता प्लीज अनम्यूट। माताजी हरे कृष्ण माताजी। यस माताजी, यू कैन स्टार्ट। अथ नवमो ओम श्री परमात्मने नमः। अथ नवमोऽध्यायः राजविद्या राजगुह्य योग। श्री भगवानुवाच इदं तु ते गुह्यतमं प्रवक्ष्याम्यनुसूयवे ज्ञानं विज्ञानसहितं यज्ञात्वा मोक्षसे शुभात्। राजविद्या राजगुह्यं पवित्रम् इदमुत्तमं प्रत्यक्षामहं धर्म्यं सुसुखं कर्तुमव्ययम्। अश्रद्धदाना पुरुषा धर्मस्यास्य परन्तप अप्राप्य मां निवर्तन्ते मृत्युं संसारवत्मनि। मया तदपिदं सर्वं जगदव्यक्तमूर्तिना मत्सानि सर्वभूतानि न चाहं तेष्ववस्थितः न च मस्तानि भूतानि पश्य मे योगमैश्वरम्। भूत
तद्बृन्न च भूतस्थो ममात्मा भूतभावनः यथाकाशस्थितो नित्यं वायुः सर्वत्र को महान् तथा सर्वाणि भूतानि मस्तानीत्युपधारय सर्वभूतानि कौन्तेय प्रकृतिं यान्ति मामिकां कल्पक्षये पुनस्थानि कल्पादौ विसृजाम्यहं प्रकृतिं स्वामवष्टभ्य विसृजामि पुनः पुनः भूतग्राममिमं कृष्णं मावशं प्रकृते वशात् न च मां तानि कर्माणि निबद्धन्ति धनञ्जय उदासीनवदासीनम् असक्तं तेषु कर्मसु मयाध्यक्षेण प्रकृतिस्तूयते सचराचरं हेतुनानेन कौन्तेय जगद्विपरिवर्तते अवजानन्ति मामूढ मानुषीं तनुमाश्रितं परं भावमजानन्तो मम भूतमहेश्वरं मोगाशामोगकर्माणो मोगज्ञानाभिचेतसः राक्षसीमासुरीं चैव प्रकृतिं मोहिनीं श्रिताः महात्मानुस्तु मां पार्थ दैवीं प्रकृतिमाश्रिताः भजन्त्यनन्यमनसो ज्ञात्वा भूतादिमव्ययम् सततं कीर्तयन्तो मां यतन्तश्च दृढव्रताः नमस्सत्यं च भक्त्या नित्ययुक्ता उपासते ज्ञानयज्ञेन चापन्ये यजन्तो मामुपासते एकत्वेन पृथक्त्वेन बहुधा विश्वतोमुखम् अहं क्रतुरहं यज्ञस्वदाहमहमौषधं मन्त्रोऽहमहमेवाज्यं महमग्निरहमुतं पिताहमस्य जगतो माता दाता पितामहः वेद्यं पवित्रमोङ्कार ऋक्साम यजुरेव च यते भर्ता प्रभुः साक्षी निवासः शरणं सुहृत् प्रभवः प्रलयस्तानं निदानं वेदमव्ययं तपाम्यहं वर्षं निगृह्णां मृत्युच्चामि च अमृतं चैव मृत्युश्च सच्चाहमर्जुन त्रैविद्या मां सोमपापूतपापः यज्ञैर्दृष्ट्वा स्वर्गतिं प्रार्थयन्ते ते पुण्यमासाद्य सुरेन्द्रलोकम् अश्नन्ति दिव्यान् देवभोगान् ते तं भुक्त्वा स्वर्गलोकं विशालं क्षीणे पुण्ये मध्यलोकं विशन्ति एवं त्रियाधर्ममनुप्रपन्ना गताङ्गतं कामकामा लभन्ते अनन्यचिन्तयन्तो मां ये जना पर्युपासते तेषां नित्याभियुक्तानां योगक्षेमं वहाम्यहम् तेऽप्यन्यदेवता भक्त्या यजन्ते श्रद्धयान्विताः तेऽपि मामेव कौन्तेय यजन्त्या विधिपूर्वकम् अहं हि सर्वयज्ञानां भोक्ता च प्रभुरेव च न तु मामभिजानन्ति तत्त्वेनातश्च वन्दिते यान्ति देवव्रता देवान् पितॄन् यान्ति पितृव्रताः भूतानि यान्ति भूतेज्या यान्ति मद्याजिनोऽपि माम् पत्रं पुष्पं फलं तोयं यो मे भक्त्या प्रयश्चति तदहं भक्त्युं प्रहृष्णामि प्रयत्तात्मनः यत्करोषि यदश्नासि यज्जुहोषि तत्तदासि यत्पश्यसि कौन्तेय तत्कुरुष्व मदर्पणम् शुभाशुभफलैरेवं मोक्षसे कर्मबन्धनैः संन्यासा योगयुक्तात्मा विमुक्तो मामुपैष्यसि समोहं सर्वभूतेषु न मे द्वेष्योऽस्ति न प्रियः ये भजन्ति तु मां भक्त्या मयि तेषु चाप्यहम् अपि तेस्तु दुराचारो भजते मामनन्यभाक् साधुरेव मन्तव्यः सम्यक् पस्थितो इसः क्षिप्रं भवति धर्मात्मा शश्वतान्ति निगच्छति कौन्तेय प्रतिजानीहि न मे भक्तः पुनश्यति मां हि पार्थ व्यपाश्रित्य येऽपि स्युः पापयोनयः स्त्रियो वैश्यस्तथा शूद्रा
तेऽपि यान्ति परां गतिम् किं पुनः ब्राह्मणा पुण्या भक्ता राजर्षयस्तथा अनित्या मां सुखं लोकमिमं प्राप्य भजस्व मां मन्मना भव मद्भक्तो मद्याजी मां नमस्कुरु मामे वैश्यति युक्तेवं आत्मानं मत्परायणः। ओम तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्म विद्यायां योगशास्त्रे श्रीकृष्णार्जुन संवादे राजविद्या राजगुह्य योगो नाम नवमोऽध्यायः। Hare Krishna, हरे कृष्णा हरे कृष्णा हरे कृष्णा कृष्ण कृष्ण हरे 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 राम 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 हरे हरे राम राम हरे राम हरे हरे राम हरे हरे राम हरे कृष्ण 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 हरे हरे राम हरे राम राम हरे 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 कृष्ण राम राम। yes, Vivek Prabhuji, please unmute. हरे कृष्ण माता जी। Hare Krishna. Yes, start Prabhuji. ओम श्री परमात्मने नमः। श्री भगवानुवाच भूय एव महाबाहो शृणु मे परमं वचः यत्तेऽहं प्रीयमाणाय वक्ष्यामि हितकाम्यया न मे विदुःसुर्गणाः प्रभवं न महर्षयः अहम् आदिर्हि देवानां महर्षीणां च सर्वशः यो मामजम् अनादिं च वेत्ति लोकं महेश्वरम् असम्मूढः समर्थ्येषु सर्वपापैः प्रमुच्यते बुद्धिर्ज्ञानम् असम्मोहः क्षमा सत्यं दमः शमः सुखं दुःखं भवो भावः भयं चाभयमेव च अहिंसा समता तुष्टिः तपोदानं यशो यशः भवन्ति भावभूतानां मत्त एव पृथग्विधाः महर्षयः सप्त पूर्वे चत्वारो मनवस्तथा भवद्भावा मानसा जाता येषां लोक इमा प्रजाः एतां विभूतिं योगं च मम यो वेत्ति तत्त्वतः सोऽविकल्पेन योगेन युज्यते नात्र संशयः अहं सर्वस्य प्रभवः मत्तः सर्वं प्रवर्तते इति मत्वा भजन्ते मां बुधा भावः समन्विताः मच्चित्ता मद्गतः प्राणः बोधयन्तः परस्परं कथयन्तश्च मां नित्यं तुष्यन्ति च रमन्ति च तेषां सततयुक्तानां भजतां प्रीतिपूर्वकं ददामि बुद्धियोगं तं येन मामुपयान्ति ते तेषामेवानुकम्पार्थम् अहम् अज्ञानजं तमः नाशयाम्यात्मभावस्थः ज्ञानदीपेन भास्वता। अर्जुन उवाच परं ब्रह्म परं धाम पवित्रं परमं भवान् पुरुषं शाश्वतं दिव्यम् आदिदेवम् अजं विभुम् आहुस्त्वां ऋषयः सर्वे देवर्षि नारदस्तथा असितो देवलो व्यासः स्वयं चैव ब्रवीषि मे सर्वमेतद्ऋतं मन्ये यन्मां वदसि केशव न हि ते भगवन् व्यक्तिं विदुर्देवान् दानवाः स्वयमेवात्मनात्मानं वित्थत्
त्वं पुरुषोत्तम भूतभावन भूतेश देवदेव जगत्पते व्यक्तुमर्हस्य शेषेण दिव्या ह्यात्मविभूतयः याभिर्विभूतिभिर्लोकान् इमांस्त्वं व्याप्य तिष्ठसि कथं विद्यामहं योगिन् त्वां सदा परिचिन्तयन् केषु केषु च भावेषु चिन्तयोऽसि भगवन्मया विस्तरेणात्मनो योगं विभूतिं च जनार्दन भूय कथय तृप्तिर्हि शृण्वतो नास्ति मेऽमृतम् श्रीभगवानुवाच हन्त ते कथयिष्यामि दिव्या ह्यात्मविभूतयः प्राधान्यतः कुरु श्रेष्ठ नास्त्यन्तो विस्तरस्य मे अहम् आत्मा गुडाकेश सर्वभूताशयस्थितः अहम् आदिश्च मध्यं च भूतानामन्त एव च आदित्यानामहं विष्णुर्ज्योतिषां रविरंशुमान् मरीचिर्मरुतामस्मि नक्षत्राणामहं शशि वेदानां सामवेदोऽस्मि देवानामस्मि वासवः इन्द्रियाणां मनश्चास्मि भूतानामस्मि चेतना रुद्राणां शङ्करश्चास्मि वित्तेशो यक्षरक्षसां वसुनां पावकश्चास्मि मेरुशिखरिणामहं पुरोधसां च मुख्यं मां विद्धि पार्थ बृहस्पतिं सेनानीनामहं स्कन्दः सरसामस्मि सागरः महर्षीणां भृगुरहं गिरामस्मेकमक्षरम् यज्ञानां जपयज्ञोऽस्मि स्थावराणां हिमालयः अश्वत्थ सर्ववृक्षाणां देवर्षीणां च नारदः गन्धर्वाणां चित्ररथः सिद्धानां कपिलो मुनिः उच्चैश्रवसमश्वानां विद्धि माममृतोद्भवम् ऐरावतं गजेन्द्राणां नराणां च नराधिपम् आयुधानामहं वज्रं धेनूनामस्मि कामधुक् प्रजनश्चास्मि कन्दर्पः सर्पाणामस्मि वासुकिः अनन्तश्चास्मि नागानां वरुणो यादसामहं पितॄणामर्यमा चास्मि यमः संयमतामहम् प्रह्लादश्चास्मि दैत्यानां कालकलयतामहम् मृगाणां च मृगेन्द्रोऽहं वैनतेयश्च पक्षिणां पवनः पवतामस्मि रामशस्त्रभृतामहम् झषाणां मकरश्चास्मि स्रोतसामस्मि जानवी सर्गाणामादिरन्तश्च मध्यं चैवाहमर्जुन अध्यात्मविद्याविद्यानां वादप्रवदतामहम् अक्षराणामकारोऽस्मि द्वन्द्वसामासिकस्य च अहमेवाक्षकालधाताहं विश्वतो मुखः मृत्युः सर्वहरश्चाहम् उद्भवश्च भविष्यताम् कीर्तिश्रीर्वाक्च नारीणां स्मृतिर्मेधा धृतिः शमः बृहत्साम तथा साम्नां गायत्री छन्दसामहं मासानां मार्गशीर्षोऽहं
ऋतूनां कुसुमाकरः द्यूतं छलयतामस्मि तेजस्तेजस्विनामहं जयोऽस्मि व्यवसायोऽस्मि सत्त्वं सत्त्ववतामहं विष्णीनां वासुदेवोऽस्मि पाण्डवानां धनञ्जयः मुनीनामप्यहं व्यासः कवीनामुशना कविः दण्डो दमयतामस्मि नीतिरस्मि जिगीषताम् मौनं चैवास्मि गुह्यानां ज्ञानं ज्ञानवतामहम् यच्चापि सर्वभूतानां बीजं ततःमर्जुन न ततस्ति विना यत् स्यात् मया भूतं चराचरम् यद्यद्विभूतिमत्सत्त्वं श्रीमदूर्जितमेव वा तत्तद्देवावगच्छत्वं मम तेजोंशसम्भवम् अथवा बहुनैतेन किं ज्ञातेन तवार्जुन विष्टभ्याहमिदं कृत्स्नम् एकांशेन स्थितो जगत् ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुन संवादे विभूतियोगो नाम 10मोऽध्यायः। हरे कृष्णा कृष्ण हरे कृष्ण कृष्ण हरे कृष्ण हरे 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 राम हरे राम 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 हरे राम हरे राम हरे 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 राम राम हरे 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 कृष्णा यशस्विनी। हरे कृष्ण माता जी। हरे कृष्ण। अत एकादशोऽध्यायः विश्वरूपदर्शनयोगः। अर्जुन उवाच मदनुग्रहाय परमं गुह्यमध्यात्मसन्नितं यत्त्वयोक्तं वचस्तेन मोहोऽयं विगतो मम। भयाप्ययो हि भूतानां श्रुतं विस्तरशो मया त्वत्तः कमलपत्राक्ष महात्म्यामपि चाव्ययम्। एवमेतद् यथा तत्त्वम् आत्मानं परमेश्वर द्रष्टुमिच्छामि ते रूपम् ऐश्वरं पुरुषोत्तम। मन्यसे यदि तच्चक्यं मया द्रष्टुमिति प्रभो योगेश्वर ततो मे त्वं दर्शयात्मानमव्ययम्। श्रीभगवानुवाच पश्य मे पार्थरूपाणि शतशोऽथसहस्रशाः नानाविधानि दिव्यानि नानावर्णाकृतीनि च। पश्यादित्यान् वसून् रुद्रान् अश्विनौ मरुतस्तथा बहून्या दृष्ट्वा पूर्वाणि पश्यश्चर्याणि भारत। इहैकस्तं जगत्कृत्स्नं पश्चाद्या सचराचरम् मम देहे गुडाकेश यच्चान्यं द्रष्टुमिच्छसि न तु मां शक्यसे द्रष्टुम् अनेनैव स्वचक्षुषा दिव्यां ददामि ते चक्षुः पश्य मे योगमैश्वरम्। संजय उवाच एवमुक्त्वा ततो राजन् महायोगेश्वरो हरिः दर्शयामास पार्थाय परमं रूपमैश्वरम्। अनेकवक्त्रानयनम् अनेकाद्भुतदर्शनम् अनेकदिव्याभरणम् दिव्यानेकोद्यतायुतम् दिव्यमाल्याम्बरधरम् दिव्यगन्धानुलेपनम् सर्वश्चर्यामयं देवम् अनन्तं विश्वतोमुखम्। दिवि सूर्यसहस्रस्य भवेद्युगापदुत्थिता यदि बाहा सदृशी सा स्यात्
भासस्तस्या महात्मनः तत्रैकस्तं जगत्कृत्स्नं धविभक्तमनेकदा अपश्य देवदेवस्य शरीरे पाण्डवस्तदा ततः सा विस्मयाविष्टो हृष्टरोमा धनञ्जयः प्रणम्य शिरसा देवं कृताञ्जलिरभाषत। अर्जुन उवाच पश्यामि देवांस्तव देवदेहे सर्वांस्तथा भूतविशेषसङ्गान् ब्रह्माणमीशं कमलासनस्थं ऋषींश्च सर्वानुर्गांश्च दिव्यान् अनेकबाहूधरवक्त्रनेत्रं पश्यामि त्वां सर्वतोऽनन्तरूपं नान्तं न मध्यं न पुनस्तवादिं पश्यामि विश्वेश्वर विश्वरूपा किरीटिनं गदिनं चक्रिणं च तेजो राशिं सर्वतो दीप्तिमन्तं पश्यामि त्वां दुर्निरीक्षं समन्तात् दीप्तानलर्क्याद्युतिमप्रमेयम् त्वमक्षरं परमं वेदितव्यं त्वमस्य विश्वस्य परं निधानं त्वमव्ययः शाश्वता धर्मगुप्ता सनातनस्त्वं पुरुषो मतो मे अनादिमध्यन्तमनन्तवीर्यम् अनन्तबाहुं शशिसूर्यनेत्रं पश्यामि त्वं दीप्तहुताशवक्त्रं स्वतेजसा विश्वमिदं तपन्तम् द्यावा पृथिव्योरिदमन्तरं हि व्याप्तं त्वैकेन दिशश्च सर्वः दृष्ट्वाद्भुतं रूपमुग्रं तवेदं लोकत्रयं प्रव्यथितं महात्मान् अमीहि त्वां सूरसङ्गा विशन्ति केचित् पीतः प्राञ्जलयो गृह्णन्ति स्वस्तीत्युक्त्वा महर्षि सिद्धसङ्गः स्तुवन्ति त्वां स्तुतिभिः पुष्कलाभिः रुद्रादित्या वासवो ये च साध्या विश्वेश्विनो मारुतश्चोष्मपाश्च गन्धर्वयक्षासुरसिद्धसङ्गा वीक्षन्ते त्वां विस्मिताश्चैव सर्वे रूपं महत्ते बहुवक्त्रनेत्रं महाबाहो बाहुरपादं बहोदरं बाहुदं श्राकरालं दृष्ट्वा लोकः प्रव्यथितास्तताहम् नभास्पृशं दीप्तमनेकवर्णं व्याताननं दीप्तविशालनेत्रं दृष्ट्वा हि त्वां प्रव्यथितान्तरात्मा धृतिं न विन्दामि शमं च विष्णु द्रंशाकरालानि चाते मुखानि दृष्टैव कालान्नलसन्निभानि दिशो न जाने न लभे च शर्मा प्रसीद देवेश जगन्निवासा अमी च त्वां धृतराष्ट्रस्य पुत्राः सर्वे सहैवावनिपालसङ्गैः भीष्मो द्रोणः सूतपुत्रस्तथासौ सहस्मादीयैरपि योधमुख्यैः वक्त्राणि ते त्वरमाणा विशन्ति दंशाकरालानि भयानकानि केचित् विलग्ना दशनान्तरेषु सन्दृश्यन्ते चूर्णितैरुत्तमाङ्गैः यथा नदीनां बहवोऽम्बुवेगः समुद्रमेवाभिमुखा द्रवन्ति तथा तवामि नरलोकवीरा विशन्ति वक्त्राण्यभिविज्वलन्ति यथा प्रदीप्तं ज्वलनं पतङ्गा विशन्ति नाशाय समृद्धवेगः तथैव नाशाय विशन्ति लोकास् तवापि वक्त्राणि समृद्धवेगाः लेलीह्यसे ग्रासमाना समन्तात्
लोकान् समग्रान् मतनैज्ज्वलद्भिः तेजोभिरापूर्य जगत् समग्रं भासस्तवोग्राः प्रतपन्ति विष्णु आख्याहि मे को भवनुग्ररूपो नमोऽस्तु ते देववरा प्रसीद विज्ञातुमिच्छामि भवन्तमाद्यं न हि प्रजानामि तव प्रवृत्तिम् श्रीभगवानुवाच कालोऽस्मि लोकाक्षयकृत् प्रवृद्धो लोकान् समाहर्तुमिह प्रवृत्तः हृतेऽपि त्वां न भविष्यन्ति सर्वे एव स्थिताः प्रत्यनिकेष योधः तस्मात् त्वमुत्तिष्ठ यशो लभस्व जित्वा शत्रुन् भुङ्क्ष्व राज्यं समृद्धम् मयैवैते निहताः पूर्वमेव निमित्तमात्रं भव सव्यसाचिन् द्रोणं च भीष्मं च जयाद्रुतं च कर्णां तथान्यानपि योधः वीरान् मया हतां स्वाजहिमा व्यतिष्ठ युध्यस्व चेतासि रणे सपत्नान् संजय उवाच एतत् श्रुत्वा वाचनं केशवस्य कृताञ्जलिर्वेपमाना किरीटी नमस्कृत्वा भूय एवाह कृष्णं सगद्गदं भीतः प्रणम्य अर्जुन उवाच स्थाने ऋषिकेश तव प्रकीर्त्या जगत् प्रहृष्यत्यनुरुच्यते च रक्षांसि भीतानि दिशो द्रवन्ति सर्वे नमस्यन्ति च सिद्धसङ्गः कस्माच्च तेन नमरेन्महात्मा गरीयसे ब्रह्मणोऽप्यादिकर्त्रे अनन्तदेवेश जगन्निवास त्वमक्षरं सदसतत्परं यत् त्वमादिदेवा पुरुषः पुराणस्त्वमस्य विश्वस्य परं निधानम् प्रीतासि वेद्यं च परं च धाम त्वया ततं विश्वमनन्तरूपा वायुर्यमोऽग्निर्वरुणाशुशाकः प्रजापतिस्त्वं प्रपितामहश्च नमो नमस्तेस्तु सहस्रकृत्वः पुनश्च भूयोऽपि नमो नमस्ते नमः पुरस्तात् पृष्ठतस्ते नमोऽस्तु ते सर्वथा एव सर्व अनन्तवीर्यामितविक्रमस्त्वं सर्वं समाप्नोषि ततोऽसि सर्वः सखेति मत्वा प्रसवं यदुक्तं हे कृष्ण हे यादव हे सखेति अजानता महिमानं तवेदं मया प्रमादात् प्रणयेन वापि यच्चावहासार्थमसत्कृतोषि विहारशय्यासनभोजनेषु एकोत्तवाप्यच्युता तत्समक्षं तत्क्षामये त्वामहमप्रमेयम् पितासि लोकस्य चराचरस्य त्वमस्य पूज्यश्च गुरुर्गरीयान् नाद्वत्समोऽस्त्यभेदिका कुतोऽन्यो लोकत्रयेऽप्या प्रतिमा प्रभाव तस्मात् प्रणम्य प्रणिधाय कायं प्रसादये त्वामहमीशमीड्यम् पितेव पुत्रस्य सखेव सख्युः प्रिया प्रिययार्हसि देव सोढुम् अदृष्टपूर्वं हृषितोऽस्मि दृष्ट्वा भयेन च प्रव्यथितं मनो मे तदेव मे दर्शयादेव रूपं प्रसीद देवेश जगन्निवास
किरीटिनं गदिनं चक्रहस्तम् इच्छामि त्वां द्रष्टुमहं तथैव तेनैव रूपेण चतुर्भुजेन सहस्रबाहो भव विश्वमूर्ते। श्रीभगवानुवाच मया प्रसन्नेन तवार्जुनेदं रूपं परं दर्शितमात्मयोगात् तेजोमयं विश्वमनन्तमाद्यं यन्मे त्वदन्येन न दृष्ट्वा पूर्वम् न वेदयज्ञात्ययनैर्न दानैः न च क्रियाभिर्न तपोभिरुग्रैः एवं रूपः शक्य अहं नृलोके द्रष्टुं त्वदन्येन कुरु प्रवीरा। मा ते व्यथा मा च विमूढभावो दृष्ट्वा रूपं घोरमीदृक्ममेदम् व्यपेतभिः प्रीतमनः पुनस्त्वं तदेव मे रूपमिदं प्रपश्य। संजय उवाच इत्यर्जुनं वासुदेवस्ततोक्त्वा स्वकं रूपं दर्शयामास भूयः आश्वासयामास चाभीतमेनं भूत्वा पुनः सौम्य वपुर्महात्मा। अर्जुन उवाच दृष्ट्वेदं मानुषं रूपं तव सौम्यं जनार्दन इदानीमस्मि संवृत्तः सचेतः प्रकृतिं गतः। श्रीभगवानुवाच सुदुर्दर्शमिदं रूपं दृष्टवानसि यन्मम देव अप्यस्य रूपस्य नित्यं दर्शनकाङ्क्षणः। नाहं वेदैर्न तपसा न दानेन न चेज्जया शक्य एवं विधो द्रष्टुं दृष्टवानसि मां यथा भक्त्वा त्वानन्यया शक्य अहमेवां विदोऽर्जुन ज्ञातुं द्रष्टुं च तत्त्वेन प्रवेष्टुं च परन्तप। मत्कर्म कृन्मत्परमो मद्भक्तः संगवर्जितः निर्वैरः सर्वभूतेषु यः स मामेति पाण्डव। ओम तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्म विद्यायां योगशास्त्रे श्रीकृष्णार्जुन संवादे विश्वरूप दर्शन योगो नाम एकादशोऽध्यायः। हरे कृष्णा हरे कृष्णा हरे कृष्णा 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 हरे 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 राम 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 हरे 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 कृष्णा हरे कृष्णा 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 हरे हरे राम राम हरे हरे कृष्णा हरे हरे Yes, Pratibha, please unmute. हरे कृष्ण माताजी। हरे कृष्णा। ओम श्री परमात्मने नमः। श्रीमद्भगवद्गीता अथ द्वादशोऽध्यायः। अर्जुन उवाच एवं सततयुक्ता ये भक्तास्त्वां पर्युपासते ये चाप्यक्षरं व्यक्तं तेषां के योगवित्तमः। श्रीभगवानुवाच मय्यावेशमनो ये मां नित्ययुक्ता उपासते श्रद्धया परयोपेतास्ते मे युक्ततमा मताः। ये त्वक्षरं निर्देशम् अव्यक्तं पर्युपासते सर्वत्र गमचिन्त्यं च कूटस्थमचलं ध्रुवम् सन्निये ग्राम सर्वत्र समबुद्धया ते
बुद्धयः ते प्राप्नुवन्ति मामेव सर्वभूतहिते रताः क्लेशोऽधिकतरस्तेषाम् सक्तचेतसाम् अव्यक्ता हि गतिर्दुःखम् देहवद्भिर्व्याप्यते एतु सर्वाणि कर्माणि मयि सन्न्यस्य मत्पराः अनन्येनैव योगेन मां ध्यायन्त उपासते तेषामहं समुद्धर्ता मृत्यु संसारसागरात् भवामि न चिरात् पार्थ मय्यावेशितचेतसाम् मय्येव मन आधस्व मयि बुद्धिं निवेशय निवसिष्यसि मय्येव अत ऊर्ध्वन्न संशयः अत चित्तं समादातुं न शक्नोषि मयि स्थिरम् अभ्यासयोगेन ततो मामिच्छाप्तुं धनञ्जय अभ्यासेऽप्यसमर्थोऽसि मत्कर्म परमो भव मध्यर्थमपि कर्माणि कुर्वन् सिद्धिं वाप्स्यसि अथैतदप्यशक्तोऽसि कर्तुं मद्योगमाश्रिता सर्वकर्मफलत्यागन् ततः कुरु यतात्मवान् श्रेयो हि ज्ञानम् अभ्यासात् ज्ञानं ध्यानं विशिष्यते ध्यानात् कर्मफलत्यागात् शान्तिरनन्तरम् अद्वेष्टा सर्वभूतानां मैत्रः करुण एव च निर्ममो निरहङ्कारः समदुःखः सुखक्षमी सन्तुष्टः सततं योगी यतात्मा दृढनिश्चयः मय्यर्पितमनो बुद्धिर्यो भक्तः स मे प्रियः यस्मान्नो द्विजते लोको लोकोन्नो द्विजते च यः हर्षामर्षभयोगद्वैर्मुक्तो यः स च मे प्रियः अनपेक्षः शुचिर्दक्ष उदासीनो गतव्यतः सर्वारंभ परित्यागी यो मद्भक्तः स मे प्रियः यो न हृष्यति न द्वेष्टि न शोचति न काङ्क्षति शुभाशुभ परित्यागी भक्तिमान् स मे प्रियः समशत्रौ च मित्रे च तथा मानापमानयोः शीतोष्ण सुख दुःखेषु समसंगविवर्जितः तुल्यनिन्दास्तुतिर्मौनी सन्तुष्टो येन केनचित् अनिकेतस्थिरं मतिर्भक्तिमान् मे प्रियो नरः एतु धर्मामृतमिदं यथोक्तं पर्युपासते श्रद्धानां परमा मत्परमा भक्तास्तेतीव मे प्रियाः ओम तत्सत् इति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुन संवादे भक्तियोगो नाम 12ोऽध्यायः हरे कृष्णा हरे कृष्णा कृष्ण हरे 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 राम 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 हरे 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 कृष्णा हरे राम हरे हरे राम राम हरे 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 राम हरे राम हरे हरे कृष्ण कृष्ण हरे राम कृष्ण हरे Yes, Mallika, please unmute. हरे कृष्ण माता जी। हरे कृष्ण। ओम श्री परमात्मने नमः। अदा त्रयोदशाध्यायः क्षेत्रं क्षेत्रज्ञ विभागयोः। अर्जुन उवाच प्रकृतिं पुरुषं सैव क्षेत्रं क्षेत्रज्ञम् एव च एतद् वेदितुम् इच्छामि ज्ञानं ज्ञेयं च केशव। श्रीभगवानुवाच इदं शरीरं कौन्तेय क्षेत्रं नित्यभिधीयते
एतद्यो वेति तं प्राहुः क्षेत्रज्ञ इति तद्विदः। हरे कृष्ण। क्षेत्रज्ञं साभिमां वित्ति सर्वक्षेत्रेषु भारत। क्षेत्रक्षेत्रज्ञो ज्ञानं यत्तच ज्ञानं मदं मम। तत्क्षेत्रं यच्च यादृक् यद्विकारी यदश्च यत् ससयो यत्पराभवश्च तत्समासेन मे शृणु। ऋषिभिः बहुधा गीतं सन्तोभिर्विविधैः पृथक् ब्रह्मसूत्रपदैश्चैव हेतुमद्भिर्विनिश्चितैः। महाभूतान्यहङ्कारो बुद्धिरव्यक्तम् एव च इन्द्रियाणि दशैकं च पञ्चचेन्द्रियगोचरः। इच्छाद्वेषसुखं दुःखं सङ्गादश्चेदनत्रिभिः एतच्क्षेत्रं समासेन सविहारम् उदाहृतम्। अमानित्वं मदं वित्वम् अहिंसा शान्तिराजवम् आचार्योपासनं शंसं स्थैर्यं आत्मविनिग्रहः। इन्द्रियादेषु वैराग्यम् अनहङ्कार एव च जन्म मृत्यु जरा व्याधि दुःखदोषानुदर्शनम् असक्तिरनभिष्वङ्क पुत्रधारा गृहादिषु नित्यं च समचित्तत्वम् इष्टानिष्टो भवद्दिषु। मयि सानन्ययोगेन भक्तिरव्यभिचारिणी विविक्तदेशसेवित्वम् अरतिर्जनसंसदि अध्यात्मज्ञाननित्यत्वम् तत्त्वज्ञानार्थदर्शनम् एतज्ज्ञानम् इति प्रोक्तम् अज्ञानं यत्तदोऽन्यथा। ज्ञेयं यत्तत् प्रवक्ष्यामि यज्ञात्वामृतमश्नुते अनादिमत्परं ब्रह्म न सत्तन्नासतुच्यते। सर्वतः पाणिपादं तत् सर्वतोक्षिशिशोरिरं शिरोमुखं सर्वतः श्रुतिमल्लोके सर्वमावृत्य तिष्ठति। सर्वेन्द्रियगुणापासं सर्वेन्द्रियविवर्जितम् असक्तं सर्वभृच्चैव निर्गुणं गुणभोक्तृ च। बहिरन्तश्च भूतानाम् असरं चरमेव च सूक्ष्मत्वात् तत् अविज्ञेयं दूरस्तदं सान्दिकेतत् अविभक्तं स भूतेषु विभक्तम् इव संस्थितं भूतभर्तृ तत् ज्ञेयं कृष्णु प्रभविष्णु च। ज्योतिषामपि ज्योतिस्तमसः उच्यते ज्ञानं ज्ञेयं ज्ञानगम्यं हृदि सर्वस्य विष्टितम्। इति क्षेत्रं तदा ज्ञानं ज्ञेयं सोक्तं समासदः मद्भक्त एतत् विज्ञाय मद्भावयो भगवत्यते। प्रकृतिं पुरुषं सैव विद्यानादिभावभिः विहारं च गुणांश सैव वित्ति प्रकृतिसम्भवान् कार्यकारणकर्तृत्वे हेतु प्रकृतिरुच्यते। पुरुषः सुखदुःखानां भोक्तृत्वे हेतुरुच्यते। पुरुषः प्रकृतिस्थो हि भुङ्क्ते प्रकृतिजान् गुणान् कारणं गुणसङ्कोऽस्य सत्तसत्यो निर्जन्मसु। उपद्रष्टानुमन्ता च पर्दा भोक्तमहेश्वरः परमात्मेति सायुक्तो देहेऽस्मिन् पुरुषः परम्। य एवं वेत्ति पुरुषं प्रकृतिं च गुणैः सह सर्वदा वर्तमानोऽपि न स भूयोऽभिजायते। ध्यानेनात्मनि पश्यन्ति केचित्तात्मनमात्मना अन्ये साङ्ख्येन योगेन कर्मयोगेन सापरे अन्ये त्वेवमजानन्त
श्रुत्वान्येऽप्य उपासते देवि साधितरन्त्येव मृत्युं श्रुतिपरायणः यावत् सञ्चायते किञ्चित् सत्त्वं स्थावरजङ्गमं क्षेत्रक्षेत्रज्ञं संयोगात् तद्वित्ति वरदर्शभ समं सर्वेषु भूतेषु तिष्ठन्तं परमेश्वरं विनश्यत्स्व विनश्यन्तं यः पश्यति स पश्यति समं पश्यन् हि सर्वत्र समवस्थितमीश्वरं न हिनस्ति आत्मानां ततो याति परां गतिं प्रकृतैव सत्कर्माणि क्रियमाणानि सर्वशः यः पश्यति तदात्मानम् अहर्तारं स पश्यति यदा भूतप्रदक्भावम् एकस्थम् अनुपश्यति तद एव स विस्तारं ब्रह्म सम्पद्यते तदा अनादित्वा निर्गुणात्वात् परमात्मायम् अव्ययः शरीरस्थोऽपि कौन्तेय न क्रोधी न लिप्यते यदा सर्वगतं शंशम्यात् आकाशं नोपलिप्यते सर्वत्र वस्थितदेहो तदात्मानोपलिप्यते यदा प्रकाशयत्येह कृष्णं लोकमिमं रविः क्षेत्रं क्षेत्रि तदा कृष्णं प्रकाशयति भारत क्षेत्रक्षेत्रज्ञोरेवम् अन्ध्रं ज्ञानचक्षुषा भूतप्रकृतिमोक्षं च ये विदुर्यान्ति ते परम् इति ओम तत्सत् इति श्री भगवद्गीतासु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्पण संवादे क्षेत्र क्षेत्रज्ञ विभाग योग नामो त्रयोदशाध्यायः। हरे कृष्ण हरे कृष्ण हरे कृष्ण हरे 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 राम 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 हरे राम हरे राम हरे कृष्ण हरे राम हरे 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 राम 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 हरे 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 राम Yes, Aishwarya, please unmute. Aishwarya Mataji, Hare Krishna. Hare Krishna. Can you hear me? Yes. Okay. Om Shrimad Bhagavad Gita Atha Chaturdashodhyayah Gunatraya Vibhaga Yogah Shri Bhagavanuvacha Param Bhuyah Pravakshyami Gnananam Gnanamuttamam Yagnatva Munayah Sarve Param Siddhimito Gataha Idam Gnanamupashritya मम साधर्म्यमागताः सर्गेऽपि नोपजायन्ते प्रलयेन व्यथन्ति च मम यो निर्महद्ब्रह्म तस्मिन् गर्भं दधाम्यहं सम्भवः सर्वभूतानां ततो भवति भारत सर्वयोनिषु कौन्तेय मूर्तयः सम्भवन्ति यः तासां ब्रह्म महद्योनि अहं बीजप्रदः पिता सत्वं रजस्तम इति गुणः प्रकृतिसम्भवाः निबध्नन्ति महाबाहो देहे देहिनमव्ययम् तत्र सत्वं निर्मलत्वात् प्रकाशकमनामयं सुखसङ्गेन बध्नाति ज्ञानसङ्गेन चानघ रजो रागात्मकं विद्धि तृष्णासङ्गसमुद्भवं तन्निबध्नाति कौन्तेय कर्मसङ्गेन देहिनम् तमस्त्वज्ञानजं विद्धि मोहनं सर्वदेहिनां प्रमादालस्य निद्राभिः तन्निबध्नाति भारत सत्वं सुखे संजयति रजः कर्मणि भारत ज्ञानमावृत्य तु तमः प्रमादे संजयत्युत रजस्तमश्चाभिभूय सत्वं भवति भारत रजसत्वं तमश्चैव तमसत्वं रजस्तथा
सर्वद्वारेषु देहेऽस्मिन् प्रकाश उपजायते ज्ञानं यदा तदा विद्यात् विवृद्धं सत्त्वमित्युत लोभ प्रवृत्तिरारम्भः कर्मणामशमस्पृहा रजस्येतानि जायन्ते विवृद्धे भरतर्षभा अप्रकाशो प्रवृत्तिश्च प्रमादो मोह एव च तमस्येतानि जायन्ते विवृद्धे कुरु नन्दन यदा सत्त्वे प्रवृद्धे तु प्रलयं याति देहभृत् तदोत्तमविदां लोकान् अमलान् प्रतिपद्यते रजसि प्रलयं गत्वा कर्मसङ्गिषु जायते तथा प्रलीनस्तमसि मूढयोनिषु जायते कर्मणः सुकृतस्याहुः सात्विकं निर्मलं फलम् रजसस्तु फलं दुःखम् अज्ञानं तमसः फलम् सत्त्वात् सञ्जायते ज्ञानं रजसो लोभ एव च प्रमादमोहौ तमसो भवतो ज्ञानमेव च ऊर्ध्वं गच्छन्ति सत्त्वस्ताः मध्ये तिष्ठन्ति राजसाः जगन्यगुणवृत्तिस्ताः अधो गच्छन्ति तामसाः नान्यं गुणेभ्यः कर्तारं यदा द्रष्टानुपश्यति गुणेभ्यश्च परं वेति मद्भावं सोऽधिगच्छति गुणानेतानतीत्यत्रीन् देहि देहसमुद्भवान् जन्म मृत्यु जरा दुःखैः विमुक्तो मृतमश्नुते अर्जुन उवाच कैर्लिङ्गैस्त्रीन् गुणानेतान् अतीतो भवति प्रभो किमाचारः कथं चैतान् त्रीन् गुणान् अतिवर्तते श्रीभगवानुवाच प्रकाशं च प्रवृत्तिं च मोहमेव च पाण्डव न द्वेष्टि सम्प्रवृत्तानि न निवृत्तानि काङ्क्षति उदासीनवदासीनो गुणैर्यो न विचाल्यते गुणा वर्तन्त इत्येव योऽवतिष्ठति नेङ्गते समदुःखसुखस्वस्थः समलोष्टाश्मकाञ्चनः तुल्यप्रिया प्रियो धीर तुल्यनिन्दात्मसंस्तुतिः मानापमानयोस्तुल्यः तुल्यो मित्रारिपक्षयोः सर्वारम्भपरित्यागी गुणातीतः स उच्यते माञ्चयो व्यभिचारेण भक्तियोगेन सेवते सगुणान् समतीत्यैतान् ब्रह्म भूयाय कल्पते ब्रह्मणो हि प्रतिष्ठाहम् अमृतस्याव्ययस्य च शाश्वतस्य च धर्मस्य सुखस्यैकान्तिकस्य च ॐ तत्सत् इति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुन संवादे गुणत्रय विभागयोगो नाम चतुर्दशोऽध्यायः। हरे कृष्ण कृष्ण हरे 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 राम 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 हरे कृष्ण हरे हरे राम राम हरे कृष्ण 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 हरे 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 राम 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 हरे हरे। हरे कृष्ण जय श्री माता जी प्लीज अनम्यूट ಮಾಡಿ। हरे कृष्ण माताजी हरे कृष्ण। श्रीमद् भगवद गीता अथ पंचदशोऽध्यायः पुरुषोत्तम प्राप्ति योगः। श्री भगवानुवाच ऊर्ध्वमूलमदः शाकम् अश्वत्थं प्राहुरव्ययम् छन्दांसि यस्य पर्णानि
यस्यं वेद स वेदवित् अधश्चोर्ध्वं प्रस्तुतास्तस्य शाखाः गुणप्रवृद्धविषयप्रवालाः अधश्च मूल्यानुसन्ततानि कर्मानुबन्धीनि मनुष्यलोके न रूपमस्येह ततोपलभ्यते नान्तो न चादिर्न च सम्प्रतिष्ठा अश्वत्थमेनं सुमिरूढमूलम् अशङ्गशस्त्रेण दृढेन चित्वा ततः पदं तत्परिमार्गितव्यम् यस्मिन् गता न निवर्तन्ति भूयः तमेव चाद्यं पुरुषं प्रपद्ये यत्यं प्रवृत्ति प्रस्तुता पुराणी निर्मानमोहजितसङ्गदोषाः आध्यात्मनित्या विनिवृत्तिकामाः द्वन्द्वैर्मुक्ता सुखदुःखसंज्ञैः गच्छन्ति मूढा पदमव्ययं तत् न तद्भासयते सूर्यः न शशङ्कानुपावकः यद्गत्वा न निवर्तन्ते तद्धाम परमं मम मामैवांशो जीवलोके जीवभूतः सनातनः मनःषष्ठानि इन्द्रियाणि प्रकृतिस्थानि कर्ष्यते शरीरं यदवाप्नोति यच्चाप्युत्क्रामतीश्वरः गृहीत्वैतानि संयाति वायुर्गन्धानि वाशयात् श्रोत्रं चक्षुस्पर्शनं च रसनं घ्राणमेव च अधिष्ठाय मनश्चायं विषयानुपसेवते उत्क्रमन्तं स्थितं वापि भुञ्जानं वा गुणान्वितं विमूढानानुपश्यन्ति पश्यन्ति ज्ञानचक्षुषः यतन्तो योगिनश्चैनं पश्यन्त्यात्मनवस्थितं यतन्तोऽप्यकृतात्मानः नैनं पश्यन्त चेतसः यदादित्यगतं तेजो जगद्भासयतेऽखिलं यश्चन्द्रमति यच्चाग्नौ तत्तेजो विद्धि मामकं गामाविश्य च भूतानि धारयाम्यहमोजसा पुष्णामि चौषधी सर्वाः सोमो भूत्वा रसात्मकः अहं वैश्वानरो भूत्वा प्राणिनां देहमाश्रितः प्राणापानसमायुक्तः पचामन्यं चतुर्विधं सर्वस्य चाहं हृदि सन्निविष्टो मत्तस्मृजानमपोहनं च वेदैश्च सर्वैरहमेव वेद्यः वेदान्तकृद्वेदविदेह चाहं द्वाविमौ पुरुषौ लोके क्षरक्षाक्षर एव च क्षरः सर्वाणि भूतानि कूटस्थोऽक्षर उच्यते उत्तमं पुरुषस्वन्यः परमात्मेद्युतावृतः यो लोकत्रयमाविश्य बिभर्त्यव्यय ईश्वरः यस्माक्षरमतीतोऽहम् अक्षरादपि चोत्तमः अतोऽस्मि लोके वेदे च प्रतितः पुरुषोत्तमः यो मामेव सम्मूढः जानाति पुरुषोत्तमं स सर्वविद् भजति मां सर्वभावेन भारतः इति गुह्यतमं शास्त्रम् इदमुक्तं मया नघ एतद्बुद्ध्वा बुद्धिमान् स्यात् कृतः कृतश्चर भारत। ओम तत्सत्। श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्म विद्याया योगशास्त्रे
श्रीकृष्णार्जुन संवादे पुरुषोत्तम प्राप्ति योग नाम पंचदशोऽध्यायः। हरे कृष्ण हरे कृष्ण कृष्ण हरे राम हरे राम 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 हरे हरे कृष्ण हरे कृष्ण कृष्ण हरे राम राम हरे राम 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 हरे हरे। Yes, Jayalakshmi DD. Please unmute. ओम श्री भगवद्गीता विभाग योगो नाम षोडशाध्यायः। श्री भगवानुवाच अभयं सत्त्वसंशुद्धिर्ज्ञानयोः व्यवस्थितिः दानं तमश्च यज्ञश्च स्वाध्यायस्तपः अहिंसा सत्यमक्रोधः त्यागः शान्तिरभैसुनम् दया भूतेष्वलोलुप्त्वं माधवं ह्री अचाबलं तेजा क्षमा धृतिः सौमत्रोः नातिमानिता भवन्ति सम्पदं देवीम् अभिजातस्य भारते दम्भो दर्भाभिमानश्च क्रोधः पारुष्यमेव च अज्ञानं चाभिजातस्य पार्थसम्पदमासुरीम् दैवी संपत् विमोक्षाय निबन्धायासुरिमदा मासुद संपदं दैवीम् अभिजातोऽसि पाण्डव दौ भूतसर्गो लोकेऽस्मिन् दैवहासुर एव च दैवो विस्तरच्च प्रोक्त आसुरं पार्थ मे शृणु प्रवृत्तिं च निवृत्तिं च जनान विदुरासुराः नौ चन्नाभिचाचारो न सत्यं तेषु विद्यते असत्यमप्रदिष्टं दे जगदाहुरनीश्वरम् अबरस्परसम्भूतं किमन्यत्कामहैतुकम् येदां दृष्टिमवष्टप्य नष्टात्मानोऽल्पबुद्धयः प्रभवन्युग्रकर्माणाः क्षयाजो जगदोहिताः काममाश्रित्य दुष्पूरं दम्भमानमदान्विताः मोहात् गृहीत्वा सद्ग्रहान् प्रवर्तन्ते शुशुवृताः चिन्तामपरिमेयां च प्रलयान्तानि पाश्रिताः कामोपभोगपरमा एतावदिति निश्चिताः आशापाशतदैर्भक्ताः कामक्रोधपरायणः ईहन्ते कामभोगार्थम् अन्यान्येनार्थसञ्चयान् इदमद्य मया लब्धम् इदं प्राप्स्ये मनोरथम् इदमस्ति तमपि मे भविष्यति पुनर्तनम् असौ मया हतः शत्रु अनिष्ये च परणापि ईश्वरोऽहं भोहि नित्योऽहं बलवान् सुखी आट्यो अभिजानवानस्मि को अन्यो हस्ति सदृशो मया यक्ष्य दास्यामि मोदिक्ष्य यज्ञज्ञानविमोहिताः अनेकचित्तविभ्रान्ता मोहजालजमावृताः प्रसक्ताः कामभोगेषु बदन्ति नरकेषु शौ आत्मसम्भाविताः स्तप्ता धनमानमदान्विताः यजन्ते नाम यज्ञस्ते दम्भेन विधिपूर्वकम् अहङ्कारं फलं दर्पं कामं क्रोधं स संश्रिताः मामात्मपरदेहेषु प्रद्विषन्तो अप्यसूयः दानहं त्रिविशद क्रूरान् संसारेषु नराधमान् क्षिपां यजस्रमसुभान् आसुरिष्वेव योनिषु आसुरीं योनिमापन्ना मूढा जन्मनि जन्मनि माम प्राप्यैव कौन्तेय ततो यान्त्यमदां गतिं त्रिविधं नरहस्येदं द्वारं नाशनात्मनः कामः क्रोधस्तथा लोभः तस्मात् ते त्रयं जयेत् देदैर्मुक्तः कौन्तेय तमोद्वारैस्त्रिभिर्नरः आसरत्यात्मनः श्रेय
यततो यादि पराङ्गतिं यया शास्त्रविधिमुत्सृज्य वर्तते कामकारदः न स सिद्धिमवाप्नोति न सुखं न पराङ्गतिं तस्मात् शास्त्रं प्रमाणं दे कार्याकार्यव्यवस्थितौ ज्ञात्वा शास्त्रविधानोक्तं कर्म कर्तुं निहरति। ओम तत्सत्। श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुन संवादे दैवासुर सम्पत् विभाग योगो नाम षोडशाध्यायः। हरे कृष्णा कृष्ण हरे हरे राम हरे राम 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 हरे कृष्ण हरे राम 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 हरे हरे। नारायण हरे कृष्ण। Please unmute. हरे कृष्ण हरे कृष्ण। हरे कृष्ण। अथ सप्तदशोऽध्यायः। अर्जुन उवाच ये शास्त्रविधिमुत्सृज्य यजन्ते श्रद्धयान्विताः तेषां निष्ठा तु का कृष्ण सत्त्वमाहो रजस्तमः। श्रीभगवानुवाच त्रिविधा भवति श्रद्धा देहिनां सा स्वभावजा सात्विकी राजसी चैव तामसी चेति तां शृणु। सत्त्वानुरूपा सर्वस्य श्रद्धा भवति भारत। श्रद्धामयोऽयं पुरुषो यो यच्छ्रद्धः स एव सः। यजन्ते सात्विका देवान् यक्षरक्षांसि राजसाः प्रेतान् भूतगणाश्चान्ये यजन्ते तामसा जनाः। अशास्त्रविहितं घोरं तप्यन्ते ये तपो जनाः दम्बाहंकारसंयुक्ताः कामरागबलान्विताः कर्षयन्तः शरीरस्थं भूतग्राममचेतसः मां चैवान्तः शरीरस्थं तान् विद्यासुरनिश्चयान्। आहारस्त्वपि सर्वस्य त्रिविधो भवति प्रियः यज्ञस्तप तथा दानं तेषां भेदमिमं शृणु। आयुः सत्त्वबलारोग्य सुखप्रीतिविवर्धनाः रस्याः सिघ्नाः स्थिरारध्या आहाराः सात्विकप्रियाः कट्वं ललवणात्युष्ण तीक्ष्णरूक्षविदाहिनः आहारा राजसस्येष्टा दुःखशोकामयप्रदाः यातयामं गतरसं पूतिपर्युषितं च यत् उच्छिष्टमपि चामेध्यं भोजनं तामसप्रियम् अफलाकाङ्क्षिभिर्यज्ञो विधिद्रष्टो य युज्यते यष्टव्यमेवेति मनः समाधाय स सात्विकः अभिसन्धाय तु फलं दम्भार्थमपि चैव यत् युज्यते भरतश्रेष्ठ तं यज्ञं विद्धि राजसं विधिहीनमसृष्टान्नं मन्त्रहीनमदक्षिणं श्रद्धाविरहितं यज्ञं तामसं परिचक्षते देवद्विजगुरुप्राज्ञ पूजनं शौचमार्जवं ब्रह्मचर्यमहिंसा च शारीरं तप उच्यते अनुद्वेगकरं वाक्यं सत्यं प्रियहितं च यत् स्वाध्यायाभ्यसनं चैव वाङ्मयं तप उच्यते मनः प्रसादः सौम्यत्वं मौनम् आत्मविनिग्रहः भावसंशुद्धिरित्येतत् तपोमानसमुच्यते श्रद्धया परया तप्तं तपस्तत्त्रिविधं नरैः अफलाकाङ्क्षिभिर्युक्तैः सात्विकं परिचक्षते सत्कारमानपूजार्थं तपोदं दम्भेन चैव यत्
क्रियते तदिहं प्रोक्तं राजसं चलमध्रुवं मूढग्राहेणात्मनो यत् पीडया क्रियते तपः परस्योत्साधनार्थं वा तत्तामसमुदारतं दातव्यमिति यद्दानं दीयतेनुपकारिणे देशे काले च पात्रे च तद्दानं सात्विकं स्मृतं यत्तु प्रत्युपकारार्थं फलमुद्दिश्य वा पुनः दीयते च परिक्लिष्टं तद्दानं राजसं स्मृतम् अदेशकाले यद्दानम् अपात्रेभ्यश्च दीयते असत्कृतम् अवज्ञातं तत्तामसमुदारतम् ॐ तत्सदिति निर्देशो ब्रह्मणस्त्रिविधः स्मृतः ब्राह्मणास्तेन वेदाश्च यज्ञाश्च विहिताः पुरा तस्मादोमित्युदारत्य यज्ञदानतपक्रियाः प्रवर्तन्ते विधानोक्ताः सततं ब्रह्मवादिनां तदित्यनभिसन्धाय फलं यज्ञतपक्रियाः दानक्रियाश्च विविधाः क्रियन्ते मोक्षकाङ्क्षिभिः सद्भावे साधुभावे च सदित्येतत् प्रयुज्यते प्रशस्ते कर्मणि तथा सच्छब्दः पार्थ युज्यते यज्ञे तपसि दाने च स्थितिस्तदिति चोच्यते कर्म चैव तदर्थीयं सदित्येवाभिधीयते अश्रद्धया हुतं दत्तं तपस्तप्तं कृतं च यत् असदित्युच्यते पार्थ न च तत्प्रेत्य नो इह। ओम तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्म विद्यायां योगशास्त्रे श्रीकृष्णार्जुन संवादे श्रद्धात्रय विभाग योगो नाम सप्तदशोऽध्यायः। हरे कृष्णा हरे कृष्णा हरे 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 राम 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 हरे कृष्ण हरे कृष्ण कृष्ण हरे कृष्ण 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 हरे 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 राम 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 हरे हरे। ಹರೇ ಕೃಷ್ಣ. ರಾಜೇಶ್ವರಿ ಪ್ಲೀಸ್ ಹ್ಯಾಂಡ್ ರೈಸ್ ಮಾಡಿ, ನೀವೆಲ್ಲಿದ್ದೀರಾ ಗೊತ್ತಿಲ್ಲ. ಹರೇ ಕೃಷ್ಣ. ರಾಜೇಶ್ವರಿ ಮಾಯಾ ಅಂತ ಇದೆಯಾ ನಿಮ್ಮ ಹೆಸರು? ಹರೇ ಕೃಷ್ಣ. ಹರೇ ಕೃಷ್ಣ. ರಾಜೇಶ್ವರಿ ಮಾತಾಜಿ ಅನ್ಮ್ಯೂಟ್ ಮಾಡಿ. MS ರಾಜೇಶ್ವರಿ ಕನೆಕ್ಷನ್ ಪ್ರಾಬ್ಲಮ್. No, not Rajeshwari Malyavantam. Rajeshwari MS, right? Yes, MS Rajeshwari ಅವರೇ ಅನ್ಮಿಟ್ ಮಾಡಿ. ಮಾತಾಜಿ ಕೇಳಿಸ್ತಾ ಇದೆಯಾ? ಈಗ ಕೇಳಿಸ್ತಾ ಇದೆ. ಹರೇ ಕೃಷ್ಣ ಮಾತಾಜಿ. ಒಂದು ನಿಮಿಷ ಮಾಡಿ. ಅಥ ಅಷ್ಟಾದಶೋಧ್ಯಾಯಃ ಶ್ರೀಮದ್ ಭಗವದ್ಗೀತಾ. ಸ್ವಲ್ಪ ಜೋರಾಗಿ ಹೇಳಿ, ಮೆಲ್ಲ ಕೇಳಿಸ್ತಾ ಇದೆ. ಒಂದು ನಿಮಿಷ, ಸ್ವಲ್ಪ ವೈಫೈ ಪ್ರಾಬ್ಲಮ್ ಇದೆ. ಕೇಳಿಸ್ತಾ ಇದೆಯಾ ಮಾತಾಜಿ ಇವಾಗ? ಎಸ್ ಎಸ್. ಜೋರಾಗಿದೆಯಾ? ಹಾ. ಮಾತಾಜಿ ಇಲ್ಲ ಕೇಳ್ತಾ ಇಲ್ಲ, ತುಂಬಾ ಮೆಲ್ಲ ಇದೆ. ಪ್ಲೀಸ್ ಚೆಕ್ ಮಾಡಿ ನಿಮ್ಮ ಆಡಿಯೋ. ಇವಾಗ ಮಾತಾಜಿ ತುಂಬಾ ಮೆತ್ತಗೆ ಕೇಳಿಸ್ತಾ ಇದೆ ಅಮ್ಮ, ನೀವು ಸ್ವಲ್ಪ ಆಡಿಯೋ ಚೆಕ್ ಮಾಡಿ.
ಟೈಮ್ ಆಗ್ತಾ ಇದೆ, ಬೇಗ. ಕೇಳಿಸ್ತಿದ್ಯಾ? ತುಂಬಾ ಕಡಿಮೆ ಕೇಳ್ತಾ ಇದೆ. ಸ್ವಲ್ಪ ಹತ್ರ ಬಂದು ಜೋರಾಗಿ ಹೇಳಿ. ಸನ್ಯಾಸಸ್ಯ ಮಹಾಬಾಹೋ. ಕೇಳಿಸ್ತಿದ್ಯಾ ಮಾತಾಜಿ? ಸ್ವಲ್ಪ ಜೋರಾಗಿ ಹೇಳಕ್ಕಾಗತ್ತಾ? ತುಂಬಾ ಮೆತ್ತ ಕೇಳಿಸ್ತಾ ಇದೆ. ಸನ್ಯಾಸಸ್ಯ ಮಹಾಬಾಹೋ ತತ್ವಮಿಚ್ಛಾಮಿ ವೇದಿತುಂ. ಸರಿ ಇದೆಯಾ ಮಾತಾಜಿ? ಎಸ್ ಎಸ್. ತ್ಯಾಗಸ್ಯ ಚ ಹೃಷಿಕೇಶ ಪೃಥಕ್ಕೇಶಿ ನಿಷೂದನ. ಶ್ರೀ ಭಗವಾನುವಾಚ ಕಾಮ್ಯಾನಾಂ ಕರ್ಮಣಾಂ ನ್ಯಾಸಂ ಸನ್ಯಾಸಂ ಕವಯೋ ವಿದುಃ ಸರ್ವಕರ್ಮ ಫಲತ್ಯಾಗಂ ಪ್ರಾಹುಸ್ತಾಗ್ಯಂ ವಿಚಕ್ಷಣಾಃ. ತ್ಯಾಜ್ಯಂ ದೋಷವದಿತ್ಯೇಕೆ ಕರ್ಮ ಪ್ರಾಹುರ್ಮನೀಷಿಣಃ. ಯಜ್ಞದಾನ ತಪಃ ಕರ್ಮ ನ ತ್ಯಾಜ್ಯಮಿತಿ ಚಾಪರೇ. ನಿಶ್ಚಯಂ ಶೃಣು ಮೇ ತತ್ವಾ ತ್ಯಾಗೇ ಭರತ ಸತ್ತಮ. ತ್ಯಾಗೋ ಹಿ ಪುರುಷ ವ್ಯಾಘ್ರಃ ತ್ರಿವಿಧ ಸಂಪ್ರಕೀರ್ತಿತಃ. ಯಜ್ಞದಾನ ತಪಃ ಕರ್ಮ ನ ತ್ಯಾಜ್ಯಂ ಭವತಿ ಶೃಣು. ಯಜ್ಞದಾನ ತಪಃ ಕರ್ಮ ನ ತ್ಯಾಜ್ಯಂ ಕಾರ್ಯಮೇವ ತತ್. ಯಜ್ಞೋ ದಾನಂ ತಪಶ್ಚೈವ ಪಾವನಾನಿ ಮನೀಷಿಣಾಂ. ಏತಾನ್ಯಪಿ ತು ಕರ್ಮಾಣಿ ಸಂಗಂ ತ್ಯಕ್ತ್ವಾ ಫಲಾನಿ ಚ ಕರ್ತವ್ಯಾನೀತಿ ಮೇ ಪಾರ್ಥ ನಿಶ್ಚಿತಂ ಮತಮುತ್ತಮಂ. ನಿಯತಸ್ಯ ತು ಸನ್ಯಾಸಃ ಕರ್ಮಣೋ ನೋಪಲಿಪ್ಯತೆ. ಮೋಹಾಸ್ತಸ್ಯ ಪರಿತ್ಯಾಗಃ ತಾಮಸಃ ಪರಿಕೀರ್ತಿತಃ. ದುಃಖಮಿತ್ಯೇವ ಯತ್ಕರ್ಮ ಕಾಯಕ್ಲೇಶಭಯಾತ್ಮಜೇತ್. ಸಕೃತ್ವಾ ರಾಜಸಂ ತ್ಯಾಗಂ ನೈವ ತ್ಯಾಗಫಲಂ ಲಭೇತ್. ಕಾರ್ಯಮಿತ್ಯೇವ ಯತ್ಕರ್ಮ ನಿಯತಂ ಕ್ರಿಯತೇರ್ಜುನ. ಸಂಗಂ ತ್ಯಕ್ತ್ವಾ ಫಲಂ ಚೈವ ಸತ್ಯಾಗಃ ಸಾತ್ವಿಕೋ ಮತಃ. ನ ದ್ವೇಷ್ಟ್ವ ಕುಶಲಂ ಕರ್ಮ ಕುಶಲೇನಾನುಷಜ್ಯತೆ. ತ್ಯಾಗಿ ಸತ್ವಸಮಾವಿಷ್ಟೋ ಮೇಧಾವಿ ಚಿನ್ನ ಸಂಶಯಃ. ನ ಹಿ ದೇಹಭೃತಾ ಶಕ್ಯಂ ತ್ಯಕ್ತುಂ ಕರ್ಮಾಣ್ಯಶೇಷತಃ. ಯಸ್ತು ಕರ್ಮ ಫಲತ್ಯಾಗಿ ಸತಾಗೀತ ವಿಧೀಯತೆ. ಅನಿಷ್ಟಮಿಷ್ಟಂ ಮಿಶ್ರಂಚ ತ್ರಿವಿಧಂ ಕರ್ಮಣಃ ಫಲಂ ಭವತ್ಯತ್ಯಾಗಿನಾಂ ಪ್ರೇತ್ಯ ನ ತು ಸನ್ಯಾಸಿನಾಂ ಕ್ವಚಿತ್. ಪಂಚೈತಾನಿ ಮಹಾಬಾಹೋ ಕಾರಣಾನಿ ನಿಬೋಧ ಮೇ. ಸಾಂಖ್ಯೇ ಕೃತಾಂತೆ ಪ್ರೋಕ್ತಾನಿ ಸಿದ್ಧಯೇ ಸರ್ವಕರ್ಮಣಾಂ. ಅಧಿಷ್ಠಾನಂ ತಥಾ ಕರ್ತ ಕರಣಂ ಚ ಪೃಥಗ್ವಿಧಂ. ವಿವಿಧಾಶ್ಚ ಪೃಥಕ್ ಶ್ರೇಷ್ಠಾಃ ದೈವಂ ಚೈವಾತ್ರ ಪಂಚಮಂ. ಶರೀರವಾಗ್ಮನೋ ವೀರ್ಯತ್ ಕರ್ಮ ಪ್ರಾರಭತೆ ನರಃ. ನ್ಯಾಯಂ ವಾ ವಿಪರೀತಂ ವಾ ಪಂಚೈತೆ ತಸ್ಯ ಹೇತವಃ. ತತ್ರೈವಂ ಸತಿ ಕರ್ತಾರಂ ಆತ್ಮಾನಂ ಕವೇಲಂ ಯುತಃ. ಪಶ್ಯತ್ಯ ಕೃತ ಬುದ್ಧಿತ್ವಾತ್ ನ ಪಶ್ಯತಿ ದುರ್ಮತಿಃ. ಯಸ್ಯ ನಾಹಂಕೃತೋ ಭಾವಃ ಬುದ್ಧಿರ್ಯಸ್ಯ ನ ಲಿಪ್ಯತೆ. ಹತ್ವಾಪಿ ಸಮಾಯಿಮಾನ್ ಲೋಕಾನ್ ನ ಹಂತಿ ನ ನಿಬಧ್ಯತೆ. ಜ್ಞಾನಂ ಜ್ಞೇಯಂ ಪರಿಜ್ಞಾತ ತ್ರಿವಿಧಾ ಕರ್ಮ ಚೋದನಾ. ಕರಣಂ ಕರ್ಮ ಕರ್ತೇತಿ ತ್ರಿವಿಧ ಕರ್ಮ ಸಂಗ್ರಹಃ. ಜ್ಞಾನಂ ಕರ್ಮ ಚ ಕರ್ತಾ ಚ ತ್ರಿದೈವ ಗುಣವೇದತಃ. ಪ್ರೋಚ್ಯತೆ ಗುಣಸಂಖ್ಯಾನೆ ಯಥಾವತ್ ಶೃಣುತಾನ್ಯಪಿ. ಸರ್ವಭೂತೇಷು ಯೇನೈಕಂ ಭಾವಮವ್ಯಯಮೀಕ್ಷತೆ. ಅವಿಭಕ್ತಂ ವಿಭಕ್ತೇಷು ತಜ್ಞಾನಂ ವಿತ್ತಿ ಸಾತ್ವಿಕಂ. ಪೃಥಕ್ತ್ವೇನ ತು ಯಜ್ಞಾನಂ ನಾನಾಭಾವಾನ್ ಪೃಥಗ್ವಿಧಾನ್. ವೇತ್ತಿ ಸರ್ವೇಷು ಭೂತೇಷು ತಜ್ಞಾನಂ ವಿದ್ಧಿ ರಾಜಸಂ. ಯತ್ತು ಕೃತ್ಸ್ನವದೈಕಸ್ಮಿನ್ ಕಾರ್ಯೇ ಸಕ್ತಮಹೈತುಕಂ.
अतर्त्वार्थवदल्पञ्च तत्तामसमुदाहृतम् नियतं सङ्गरहितम् अरागद्वेषतः कृतम् अपलप्रेप्सुना कर्म यत्तत् सात्विकमुच्यते यत्तु कामेप्सुना कर्म साहङ्कारेण वा पुनः क्रियते बहुलायासं तद्राजसमुदाहृतम् अनुबन्धं क्षयं हिंसाम् अनवीक्ष्य च पौरुषम् मोहादारभ्यते कर्म यत्ततामसमुच्यते मुक्तसङ्गोह बम्बादि धृत्युत्साहमसमन्वितः सिद्ध्य सिद्ध्योर्निर्विकारः कर्ता सात्विक उच्यते रागी कर्मफलप्रेप्सु लुब्धो हिंसात्मको शुचिः हर्षशोकान्वितः कर्ता राजसः परिकीर्तितः अयुक्तप्राकृतस्तब्धः शठो नैष्कृतिकोलसः विषादी दीर्घसूत्री च कर्ता तामस उच्यते बुद्धेर्भेदं धृतेश्चैव गुणतस्त्रिविधं शृणु प्रोच्यमानमशेषेण पृथक्त्वेन धनञ्जय प्रवृत्तिं च निवृत्तिं च कार्याकार्ये भयाभये बन्धं मोक्षं च या वेत्ति बुद्धि सा पार्थ सात्विकी यया धर्ममधर्मं च कार्यं च कार्यमेव च अयतावत् प्रजानाति बुद्धिः सा पार्थ राजसी अधर्मं धर्ममिति या मन्यते तमसावृता सर्वार्थान् विपरीतांश्च बुद्धिः सा पार्थ तामसी धृत्या यया धारयते मनः प्राणेन्द्रियक्रियाः योगेनाव्यभिचारिण्या धृतिः सा पार्थ सात्विकी यया तु धर्मकामार्थान् धृत्या धारयतेऽर्जुन प्रसङ्गेन फलाकाङ्क्षी धृतिः सा पार्थ राजसी यया स्वप्नं भयं शोकं विषादं मदमेव च न विमुञ्चति धर्मेधा दुर्मेधाः धृतिः सा पार्थ तामसी सुखं त्विदानीं त्रिविधं शृणु मे भरतर्षभ अभ्यासाद्रमते यत्र दुःखान्तां च निगच्छति यत्तदग्रे विषमिव परिणामे मृतोपहम् तत्सुखं सात्विकी प्रोक्तम् आत्मबुद्धि प्रसादजमम् विषयेन्द्रिय संयोगात् यत्तदग्रे मृतोपमम् परिणामे विषमिव तत्सुखं राजसंस्मृतम् यदग्रे चानुबन्धे च सुखं मोहनमात्मनः निद्रालस्य प्रमादोत्तम तत्तामसमुदाहृतम् न तदस्ति पृथिव्यां वा दिवि देवेषु वा पुनः सत्वं प्रकृतिजैर्मुक्तं यदेभिः सात्विभिर्गुणैः ब्राह्मणक्षत्रियविषां शूद्राणां च परन्तप कर्माणि प्रविभक्तानि स्वभावप्रभवैर्गुणैः शमोदमस्तपः शौचं क्षान्तिरार्जवमेव च ज्ञानं विज्ञानमास्तिक्यं ब्रह्मकर्म स्वभावजम् शौर्यं तेजो धृतिर्दाक्ष्यं युद्धे चाप्यपलायनम् दानमीश्वरभावश्च क्षात्रं कर्म स्वभावजम् कृषिगौरक्ष्यवाणिज्यं वैश्यकर्म स्वभावजम् परिचर्यात्मकं कर्म शूद्रस्यापि स्वभावजम् स्वे स्वे कर्मण्यभिरतः संसिद्धिं लभते नरः स्वकर्मनिरतः सिद्धिं यथा विन्दति तच्छृणु यतः प्रवृत्तिर्भूतानां येन सर्वमिदं ततं स्वकर्मणा तमभ्यर्च्य सिद्धिं विन्दति मानवः श्रेयान् स्वधर्मो विगुणः परधर्मा स्वनुष्ठितान् स्वभावनियतं कर्म कुर्वन्नाप्नोति किल्बिषम् सहजं कर्म कौन्तेय सदोषमपि न त्यजेत् सर्वारम्भा हि दोषेण
धूमेनाग्निरिवावृताः असक्तबुद्धिः सर्वत्र जितात्मा विगतस्पृहः नैष्कर्म्य सिद्धिं परमां सस्यासेनाधिगच्छति सिद्धिं प्राप्तो यथा ब्रह्म तथाप्नोति निबोध मे समासेनैव कौन्तेय निष्ठा ज्ञानस्य या परा बुद्ध्या विशुद्धया युक्तः धृत्यात्मानं नियम्य च शब्दादीन् विषयास्तक्त्वा रागद्वेषौ युधस्य च विविक्तसेविलग्वाशी यतवा कायमानसः ध्यानयोगपरो नित्यं वैराग्यं समुपाश्रितः अहङ्कारं बलं दर्पं कामं को क्रोधं परिग्रहं विमुच्य निर्ममः शान्तो ब्रह्मभूयाय कल्पते ब्रह्मभूतप्रसन्नात्मा न शोचति न काङ्क्षति समः सर्वेषु भूतेषु मद्भक्तिं लभते परां भक्त्या मामभिजानाति यावान्यस्यास्मि तत्त्वतः ततो मां तत्त्वतो ज्ञात्वा विशते तदनन्तरं सर्वकर्माण्यपि सदा कुर्वाणो मद्व्यपाश्रयः मत्प्रसादादवाप्नोति शाश्वतं पदमव्ययं चेतसा सर्वकर्माणि मयि सन्न्यस्य मत्परः बुद्धियोगमुपाश्रित्य मच्चित्तः सततं भव मच्चित्तः सर्वदुर्गाणि मत्प्रसादात् तरिष्यसि अत चेतमहङ्कारात् न श्रोष्यसि विनङ्क्षसि यदहङ्कारमाश्रित्य न योऽस्य इति मन्यसे मिथ्यैव व्यवसायस्ते प्रकृतिस्त्वां नियोक्ष्यति स्वभावजेन कौन्तेय निबद्धस्वेन कर्मणा कर्तुं नेच्छसि यन्मोहात् करिष्यस्य वशोऽपि तत् ईश्वरः सर्वभूतानां हृद्देशेऽर्जुन तिष्ठति भ्रामयन् सर्वभूतानि यन्त्रारूढानि मायया तमेव शरणं गच्छ सर्वभावेन भारत तत्प्रसादात् परां शान्तिं स्थानं प्राप्स्यसि शाश्वतम् इति मे इति ते ज्ञानमाख्यातं गुह्याद् गुह्यतरं मया विमैष्यत्तदशेषेण यत्तेजसि यथा कुरु सर्वगुह्यतमं भूयः शृणु मे परमं वचः इष्टोऽसि मे दृढमिति ततो वक्ष्यामि ते हितं मन्मना भव मद्भक्तो मद्याजी मां नमस्कुरु मामे वैश्यसि सत्यं ते प्रतिजाने प्रियोऽसि मे सर्वधर्मान् परित्यज्य मामेकं शरणं व्रज अहं त्वा सर्वपापेभ्यः मोक्षयिष्यामि मा शुचः इदं ते न तपस्काय न भक्ताय कदाचन न चाशुश्रूषुवे वाच्यं न च मां योऽभ्यसूयति यैमिमं परमं गुह्यं मद्भक्तेष्वभिधास्यति भक्तिं मयि परां कृत्वा मामे वैष्यत्य संशयः न च तस्मान्मनुष्येषु कश्चिन्मे प्रियकृत्तमः भविता न च मे तस्मात् अन्यप्रियतरो भुवि अद्येष्यते च इमं धर्म्यं संवादमावयोः ज्ञानयज्ञेन तेनाहम् इष्टस्यामिति मे मतिः श्रद्धावाननसूयश्च शृणुयादपि यो नराम् सोऽपि मुक्तः शुभान् लोकान् प्राप्नुयात् पुर्यकर्मणाम् कच्चेदेतत् श्रुतं पार्थ त्वयैकाग्रेण चेतसा कच्चिदज्ञानसम्मोहः प्रनष्टस्ते धनञ्जय अर्जुन उवाच नष्टो मोहस्मृतिर्लब्धा तत्प्रसादान्मयाच्युत स्थितोऽस्मि गतसन्देहः करिष्ये वचनं तव सञ्जय उवाच इत्यहं वासुदेवस्य पार्थस्य च महात्मनः
संवादमिमम श्रौषम् अद्भुतं रोमहर्षणम् व्यासप्रसादात् श्रुतवान् एतद्गुह्यमहं परम् योगं योगेश्वरात् कृष्णात् साक्षात् कथयतः स्वयं राजन् संस्कृत्य संवादमिममद्भुतं केशवार्जुनयो पुण्यं हृष्यामि च मुहुर्मुहुः तच्च संस्कृत्य रूपमत्यद्भुतं हरे विस्मयो मे महान् राजन् हृष्यामि च पुनः पुनः यत्र योगेश्वर कृष्णो तत्र पार्थो धनुर्धरः तत्र विजयो भूति ध्रुवा नीतिर्मतिर्मम। ओम तत्सत् इति श्रीमद्भगवद्गीतासु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुन संवादे मोक्षसंन्यासयोगो नाम 18 हरे कृष्णा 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 हरे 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 राम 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 हरे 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 कृष्णा कृष्णा राम राम हरे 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 कृष्णा हरे कृष्णा राम हरे हरे हरे। श्रीमद् भगवद गीता ग्रंथराज की जय, श्रील प्रभुपाद की जय, श्रील गुरुदेव की जय, अनंत कोटि वैष्णव वृंद की जय, निताय गौर प्रेमानंदे हरि हरि बोल। Hare Krishna, dear devotees. On behalf of ISKCON Mangaluru, I would like to sincerely thank all the reciters for their time and effort, and also the devotees for joining us to make this program a great success. We are grateful for the continued support each of you have displayed and appreciate your generous contributions for our noble cause. You may contribute through the link shared in the chat box. Hare Krishna. Also, for next Ekadashi, if you would like to recite any chapters, please write your